నమస్తే, నేను మీ కుప్ప పద్మిని. ఇన్నాళ్ళు మీ సపోర్ట్ ని నాకు అందిస్తూ, మీ ప్రేమని నాకు అందిస్తున్న ప్రతి ఒక్కరికి కృతజ్ఞతలు. ఇప్పుడు చూడబోతున్న ఈ వీడియో కూడా ఖచ్చితంగా మీకు ఉపయోగపడుతుంది. లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసి మీ ఇష్టాన్ని అలాగే మీ సపోర్ట్ ని నాకు అందించండి. అలాగే ఈ వీడియో పట్ల మీ అభిప్రాయాన్ని కమెంట్ సెక్షన్ లో కమెంట్ చేసి నాకు తెలియజేయండి. నమస్తే. వీక్షకులకు స్వాగతం. ఇవాళ పంచమి, అమ్మవారి వారాహి నవరాత్రుల్లో మనం 5వ రోజుకి చేరుకున్నాం. అమ్మవారు పంచమాతృక, సప్తమాతృకల్లో అమ్మవారు పంచమీ దేవి అన్నమాట. కాబట్టి మనం ద్వాదశ నామాల్లో కూడా ఓం పంచమ్యై నమః అని చదువుకుంటాం. అయితే అమ్మవారికి ఇవాళ సహస్ర కమలాలతో పూజ చేయాలనే సంకల్పం వచ్చింది. అందుకే అందరం రెడీ చేస్తున్నాం కమలాలన్నింటినీ కూడా చక్కగా అమ్మవారికి పూజ చేయడానికి. మరి లలిత అమ్మవారు ఆ శ్రీచక్ర సింహాసిని అమ్మవారికి మంత్రిని అంటే శ్యామలమ్మకి, అలాగే దండనాథ అని వారాహి అమ్మవారిని తనలోంచే సృజించారట. ఎలా అయితే ఒక దీపం వెలుగులో నుంచి ఇంకొక దీపాన్ని మనం వెలిగించుకుంటామో, అలాగే అమ్మవారి స్వరూపం నుంచే ఇటు శ్యామలమ్మ అటు వారాహి అమ్మవారిని అమ్మవారు సృజించారు అని దేవి భాగవతంలో మనకి లలిత ఉపాఖ్యానంలో కనబడుతూ ఉంటుంది. అయితే అమ్మవారు గేయచక్ర రథారూఢిని మంత్రిని పరిసేవిత, అంటే శ్యామలమ్మేమో గేయచక్రం ఇచ్చారట. అమ్మవారి రథంలో నుంచే అమ్మవారు ఇంకొక రథాన్ని తీసి గేయచక్రం మంత్రిని అమ్మవారికి ఇచ్చారట. కిరిచక్ర రథారూఢ దండనాథ పురస్కృత, అమ్మవారికి వారాహి అమ్మవారికి ఏమో కిరిచక్రాన్ని అమ్మవారు ఇచ్చారట. అలాగే ఆజ్ఞ చక్రేశ్వరిగా అమ్మవారిని ఎందుకు అని అంటాము అనంటే, ఆ శ్రీచక్ర సింహాసిని లలిత పరభట్టారికాదేవి కనుబొమ్మల నుంచి అమ్మవారికి రోకలి నాగలి సృజించి ఇచ్చారట మన లలిత అమ్మవారు, అంటే వారాహి అమ్మవారికి. అంటే అమ్మవారి కనుసన్నల్లోనే అన్ని అయిపోతాయన్నమాట. కనుబొమ్మలు ఇలా ఒక్కసారి అమ్మవారు ఏదైనా పని చెయ్యాలి అని అంటే కనుబొమ్మల కదలికతో మనం అర్థం చేసుకోవచ్చు అమ్మవారు ఏ పని చేయాలనుకుంటున్నారు అనేది. అలాంటి కనుబొమ్మల నుంచి అమ్మవారికి రోకలి నాగలి ఇచ్చారు అని అంటే అక్కడ అమ్మవారికి ఆజ్ఞా చక్రేశ్వరిగా అమ్మవారిని నియమించారు అని అర్థం. మరి వారాహి అమ్మవారిని గనక మనం పూజిస్తే సకల పాపాలు పంచమహాపాతకాలని చేసి ఉంటారు. క్రితం జన్మలో ఉన్న పాపాలు కానివ్వండి, ఈ జన్మలో చేసిన పాపాలు కానివ్వండి, అవన్నీ కూడా పటాపంచలు అవుతాయి అనేది ఖచ్చితంగా మనం ఇది చదువుతున్నప్పుడు మనకి అర్థమవుతుంది అనమాట. అలాగే వారాహి అమ్మవారు బండాసురుణ్ణి వధించాలి అనుకొని బయలుదేరినప్పుడు విపరీతమైన నాదాలు వినపడ్డాయట. అన్ని నాదాలు చాలా ఉత్కృష్టమైనవి, అలాగే మహా శుభప్రదమైన నాదాలు వినిపించాయట. కాబట్టి అలాంటి అమ్మవారికి వారాహిదేవి అమ్మవారికి వాళ్ళ సహస్ర నామాలతో సహస్ర పద్మాలతో మనం అర్చన చేసుకోవడం జరుగుతుంది. అలాగే ఆ శ్రీచక్ర సింహాసినికి శ్రీచక్ర సహితంగా మనం చక్కగా అమ్మవారికి అభిషేకం చేయడం జరుగుతుంది, సహస్రనామం చేయడం జరుగుతుంది, చదువుకోవడం జరుగుతుంది. అలాగే బయట మనము చక్కగా హోమం చేసుకున్నప్పుడు మూల మంత్రంతోనూ అలాగే సహస్రనామంతో కూడా మనం హోమం చేసుకోవడం జరుగుతుంది అనమాట. వీక్షకులందరూ కూడా ఇవాళ అన్ని రోజులు జరిగే పూజ వేరు, ఇవాళ జరిగే పూజ వేరు. ఎందుకంటే పంచమి తిథి చాలా మంచిది. ఎలాంటి కష్టాలున్నా కూడా పంచమి రోజు మనం పూజ చేసుకుంటే అమ్మవారికి ఎలాంటి కష్టాలైనా కూడా తొలగిపోతాయి. ఏ రోజు విశేషత ఆ రోజు ఉంటూ ఉంటుంది. పంచమి అనేది చాలా మంచిది, ఎందుకంటే లలితా పంచమి కూడా పంచమి రోజే వస్తుంది. ఆవిడ మనం గర్భనవరాత్రుల్ని చూసుకుంటే గనక లలితా పంచమి అని చేసుకుంటాం మనం మాఘ మాసంలో కూడా. అలాగే ఇప్పుడు అమ్మవారికి పంచమి తిథి అంటే కూడా చాలా ఇష్టం, ఎందుకంటే అమ్మవారు సప్తమాతృకల్లో పంచమి అన్నమాట ఆవిడ. కాబట్టి చక్కగా చక్కగా చేసుకుందాం. అలాగే అష్టమి రోజు కూడా చాలా మంచిది, ఎందుకంటే గనక చంద్రుడు ఎన్ని కళలతో ఉన్నా అష్టమి నాడు మాత్రం ఒకటే కళతో ఉంటాడట. అందుకే అమ్మవారిని లలిత పరభట్టారకా దేవిని అష్టమి చంద్ర విభ్రాజ అంటారనమాట. అంటే ఏ సమయంలో అయినా కూడా అష్టమి చంద్రుడు ఎలాంటి కళతో అయితే ఉంటాడో రెండు అష్టములకి కూడా అలాంటి కళతోనే అమ్మవారు శోభిల్లుతూ ఉంటారు. కాబట్టి అష్టమి చంద్ర విభ్రాజ అని చదువుకోవడం జరుగుతుంది. కాబట్టి అమ్మవారు మంత్రిణీ దేవికి, వారాహి అమ్మవారికి పిల్లల్ని మీరు చూసుకుంటూ ఉండండి, ఇది మీదే అని చెప్పి అప్పచెప్పడం జరిగింది. కాబట్టి ఎలాంటి సమస్యలైనా కూడా మనం వీళ్ళిద్దరికీ దండం పెట్టుకుంటే తప్పకుండా తీరుతాయి. అత్యంత శుభప్రదమైన గుప్త నవరాత్రులు కాబట్టి ఇవి వారాహి అమ్మవారికి చెందినవి. కాబట్టి చక్కగా మనం వారాహి అమ్మవారిని ఇప్పుడు చక్కగా పూజ చేసుకుంటున్నాం. అశాంతం చూస్తూ ఉండండి, ద్వాదశ నామాలు సహస్రనామం చదువుకుంటూ ఉండండి. వీళ్ళు కుదిరితే గనక వారాహి కవచం అలాగే అమ్మవారి వారాహి స్తోత్రం కూడా చదువుకుంటూ ఉండండి. పద్మావతి నామధేయస్య సుధాకర్ నామధేయస్య సహకుటుంబస్య కాశ్యపసగోత్రస్య ప్రభావతి నామధేయస్య ఆరోగ్య ఉద్యోగాభివృద్ధ్యర్థం పునకశలగోత్రస్య అరవింద నామధేయస్య కవితా నామధేయస్య హరిప్రియా నామధేయస్య హర్షవర్ధన్ నామధేయస్య ధనప్రాప్త్యర్థం స్వగృహ ప్రాప్త్యర్థం భారద్వాసగోత్రస్య శ్రీనివాసరావు నామధేయస్య అనురాధా నామధేయస్య శ్రీరవళీ నామధేయస్య శ్రీనిధి నామధేయస్య వెంకటరాఘవేంద్ర శ్రీ హర్ష నామధేయస్య సర్వాభీష్టసిద్ధ్యర్థం వివాహప్రాప్త్యర్థం శనిశట్లగోత్రస్య రవీంద్రనామధేయస్య రాణీనామధేయస్య యజ్ఞేశనామధేయస్య జ్ఞానేశనామధేయస్య స్వగృహప్రాప్త్యర్థం విద్యావ్యాపారాభివృద్ధ్యర్థం ధనపదలగోత్రస్య కృష్ణరాజునామధేయస్య దీపానామధేయస్య సూర్యప్రకాశనామధేయస్య పల్లవీనామధేయస్య ఆరోగ్యాభివృద్ధ్యర్థం శ్రీవత్సగోత్రస్య తులసీదాసనామధేయస్య లక్ష్మీబాయినామధేయస్య సాయి కుష్వంతనామధేయస్య చిన్మయనామధేయస్య సహకుటుంబస్య ఆయురారోగ్యాభివృద్ధ్యర్థం కాశ్యపసగోత్రస్య నరసింహారావునామధేయస్య శ్యామలాదేవీనామధేయస్య భాస్వంతనామధేయస్య అభికేశ్వరనామధేయస్య స్థిరలక్ష్మీసిద్ధ్యర్థం విద్యా ప్రాప్త్యర్థం రుణబాధానివృత్త్యర్థం మార్కండేయగోత్రస్య దేవికా లక్ష్మీనామధేయస్య విశాంత్ కుమార్ నామధేయస్య వివాహ ఉద్యోగప్రాప్త్యర్థం చింతలమణిగోత్రస్య నవీన్ కుమార్ నామధేయస్య ప్రియాంకా నామధేయస్య దంపత్యోః అనుకూలితాసిద్ధ్యర్థం మల్లెపూలగోత్రస్య తరణే నామధేయస్య సుజన్ కుమార్ నామధేయస్య దంపత్యోః అనుకూలితాసిద్ధ్యర్థం ఉద్యోగాభివృద్ధ్యర్థం అక్షంతలగోత్రస్య కమరయ్య నామధేయస్య చంద్రకళానామధేయస్య ఆరోగ్యాభివృద్ధ్యర్థం పమిడిపలగోత్రస్య వెంకటశివనరేశనామధేయస్య రాణి అనురాధానామధేయస్య వందన్నామధేయస్య స్మృతినామధేయస్య చేతన్ సాయి నామధేయస్య విద్యా వ్యాపారాభివృద్ధ్యర్థం రాథోడ్గోత్రస్య ఏడుగొండలనామధేయస్య జయంతనామధేయస్య ఆశిష్ నాయక్ నామధేయస్య స్నేహనామధేయస్య విద్యా ఐశ్వర్య ఆరోగ్యాభివృద్ధ్యర్థం కాశ్యపగోత్రస్య దుర్గా భవానీ నామధేయస్య పద్మినీ నామధేయస్య వ్యాధి నివృత్త్యర్థం వ్యాధి నివారణార్థం నూజన్లగోత్రస్య హనుమంతరావు నామధేయస్య లక్ష్మీ శివపార్వతీ నామధేయస్య సత్సంతాన ప్రాప్త్యర్థం వ్యాపారాభివృద్ధ్యర్థం పమిడిపల్లగోత్రస్య రమేష్ బాబు నామధేయస్య వెంకటరమణ నామధేయస్య నాగరాజ నామధేయస్య నాగమల్లేశ్వరి నామధేయస్య దుర్గా ప్రసాద్ నామధేయస్య వసంత శ్రీసాయి నామధేయస్య వివాహ ప్రాప్త్యర్థం విద్యాభివృద్ధ్యర్థం అష్టద్రవ్య ప్రాప్త్యర్థం నీలోలగోత్రస్య జగన్నాథ నామధేయస్య లావణ్య నామధేయస్య హర్షిణీ నామధేయస్య ఆకాశ నామధేయస్య నూతన స్వగృహ ప్రాప్త్యర్థం ఉద్యోగాభివృద్ధ్యర్థం ధనంజయ గోత్రస్య గోపి శ్రీనివాస నామధేయస్య ఆరోగ్యాభివృద్ధ్యర్థం ఐశ్వర్యాభివృద్ధ్యర్థం గాంధారి గోత్రస్య కరుణాకర్ నామధేయస్య శ్రావణీ నామధేయస్య సాయి సంప్రీత్ నామధేయస్య దీక్షిత్ నామధేయస్య విద్యాభివృద్ధ్యర్థం ఆరోగ్యాభివృద్ధ్యర్థం ఐశ్వర్యాభివృద్ధ్యర్థం వల్లుట్ల గోత్రస్య సుధాకర్ నామధేయస్య నవ్యజ్యోతి నామధేయస్య కృష్ణమురారి నామధేయస్య ఐశ్వర్యాభివృద్ధ్యర్థం నష్టద్రవ్య ప్రాప్త్యర్థం రుణ విమోచనార్థం వైఢపల గోత్రస్య పాండురంగారావు నామధేయస్య సుజాత నామధేయస్య వెంకట నాగసాయి తనూజా నామధేయస్య వివాహ ప్రాప్త్యర్థం చికిచర్ల గోత్రస్య వెంకటరమణ నామధేయస్య కమలా నామధేయస్య ధీరజ నామధేయస్య సుదర్శన నామధేయస్య సనరతా నామధేయస్య ఆరోగ్యాభివృద్ధ్యర్థం మామిళ గోత్రస్య వంశీధర నామధేయస్య పూర్ణిమా నామధేయస్య యక్షితా నామధేయస్య నిర్వాణ సాయి నామధేయస్య దివాన్ శివా నామధేయస్య ఆర్థికాభివృద్ధి రుణబాధానివృత్త్యర్థం శెట్టిపల్ల గోత్రస్య ధీమంద్రనామధేయస్య మల్లీశ్వరి నామధేయస్య భరద్వాజ నామధేయస్య ఉద్యోగప్రాప్త్యర్థం ఆరోగ్య వ్యాపారాభివృద్ధ్యర్థం కర్ణాటక గోత్రస్య శివనాగమల్లేశ్వరి నామధేయస్య కిశోర్ నామధేయస్య ఆరోగ్యాభివృద్ధ్యర్థం వివాహప్రాప్త్యర్థం మాశాంతకల గోత్రస్య అనసూయా నామధేయస్య సత్యనారాయణ నామధేయస్య కవితా నామధేయస్య జాహ్నవీ నామధేయస్య సుమనశ్రీ నామధేయస్య వ్యాపారాభివృద్ధ్యర్థం రుణబాధానివృత్త్యర్థం భూలాభివృద్ధ్యర్థం రేచర్ల గోత్రస్య రవికుమార్ నామధేయస్య జ్యోతి నామధేయస్య అభిరామ్ చౌనాలి నామధేయస్య ऋणाधारवृद्ध्यर्थं उपादपरिष्कारसिद्ध्यर्थं स्वगृह प्राप्त्यर्थम् आरोग्य ऐश्वर्याभिवृद्धि विद्या प्राप्त्यर्थं उपन्यासगोत्रस्य बालकृष्णमाचार्यनामधेयस्य कात्यायनीनामधेयस्य भाव्य नागस्वाति चेण्डूर सन्तोषनामधेयस्य आनुकूल्यता सिद्ध्यर्थम् आरोग्याभिवृद्ध्यर्थं जिगुरुगोत्रस्य मुरळीमोहन्नामधेयस्य मानस्विनामधेयस्य दाम्पत्योः आनुकूल्यता सिद्ध्यर्थं वसनीलगोत्रस्य प्रदीप पटेल नामधेयस्य सुप्रजानामधेयस्य पूर्वांशनामधेयस्य शैलदानामधेयस्य शशान्तनामधेयस्य शतरामनामधेयस्य व्यापाराभिवृद्ध्यर्थं ऋणबाधानिवृत्त्यर्थं भरतगोत्रस्य पाण्डुरङ्गविठलनामधेयस्य लक्ष्मीप्रमुखानामधेयस्य मोहनकार्तिकनामधेयस्य सीतारामलक्ष्मीनामधेयस्य विद्या प्राप्त्यर्थं दुर्व्यसननिवृत्त्यर्थं मिर्यालगोत्रस्य सात्यनारायणनामधेयस्य उदयलक्ष्मीनामधेयस्य वेङ्कटनामधेयस्य अलवेलवङ्गनामधेयस्य उद्योगप्राप्त्यर्थं पैडुवलगोत्रस्य चन्द्रशेखरनामधेयस्य श्रीगायत्रीनामधेयस्य सत्सन्तानप्राप्त्यर्थं पैडुवलगोत्रस्य चार्वीनामधेयस्य आरोग्याभिवृद्ध्यर्थं भरतगोत्रस्य आनन्दरावनामधेयस्य कमलकपालिनामधेयस्य हर्षवर्धन्नामधेयस्य सर्वाभीष्टसिद्ध्यर्थं नष्टद्रव्यप्राप्त्यर्थं विवाहसिद्ध्यर्थं चिन्नचट्लगोत्रस्य मधुसूदन रावनामधेयस्य राधिकानामधेयस्य ज्योत्स्नानामधेयस्य भव्यश्रीनामधेयस्य उषाराणीनामधेयस्य ऋणबाधानिवृत्त्यर्थम् उद्योगप्राप्त्यर्थं विद्याभिवृद्ध्यर्थं चरमणीलगोत्रस्य वीरारेड्डिनामधेयस्य आदिलक्ष्मणनामधेयस्य वसुन्धरादेवीनामधेयस्य उद्योगप्राप्त्यर्थं शिवगोत्रस्य निखिलेशनामधेयस्य अर्चनानामधेयस्य अर्णेशनामधेयस्य रमादेवीनामधेयस्य चन्द्रानामधेयस्य सहकुटुम्बस्य भूगोलगोत्रस्य अच्युतकुमारनामधेयस्य ब्राह्मणीनामधेयस्य साहस शौर्येश्वरनामधेयस्य देवांशनामधेयस्य सर्वाभीष्टसिद्ध्यर्थं भरतगोत्रस्य सुब्रह्मण्यनामधेयस्य रमणानामधेयस्य विश्वज्ञ नरेशकुमारनामधेयस्य स्वरूपानामधेयस्य सहकुटुम्बस्य कुरुणालगोत्रस्य श्रीनिवासरावनामधेयस्य सुधाराणीनामधेयस्य कृष्णमनायुडुनामधेयस्य मनोश्रीनामधेयस्य अन्योन्यतासिद्ध्यर्थं सूचराम्बनामधेयस्य भरतगोत्रस्य श्रीनिवासश्रमनामधेयस्य विजयलक्ष्मीनामधेयस्य निमिषानामधेयस्य सायिनिखिलानामधेयस्य आरोग्यप्राप्त्यर्थं भरतगोत्रस्य वेङ्कटसत्यनागश्रीरामचन्द्रमूर्ति नामधेयस्य बालात्रिभुन्दरीनामधेयस्य साई अजितेशनामधेयस्य सहकुटुम्बस्य शङ्खबालगोत्रस्य बालाजिकुमारनामधेयस्य हरिणीनामधेयस्य ऐश्वर्याभिवृद्ध्यर्थम् आरोग्यप्राप्त्यर्थं पैडिबलगोत्रस्य वेङ्कटरावनामधेयस्य नलिनीनामधेयस्य वनजानामधेयस्य कृष्णकान्तनामधेयस्य गुहाराणीनामधेयस्य विवादपरिष्कारसिद्ध्यर्थं विवाहप्राप्त्यर्थं यदुनलगोत्रस्य मधुसूदन्नामधेयस्य अरुणानामधेयस्य जयसूर्यनामधेयस्य जयवर्धिनीनामधेयस्य विद्याप्राप्त्यर्थं बलवलगोत्रस्य पापारावनामधेयस्य कनकदुर्गानामधेयस्य ललितापत्नीनामधेयस्य विवाहसिद्ध्यर्थम् आरोग्यप्राप्त्यर्थं मुदनलगोत्रस्य अनिलनामधेयस्य मारधानामधेयस्य अच्युतनामधेयस्य बोधननामधेयस्य गङ्गामणनामधेयस्य गङ्गारेड्डिनामधेयस्य लक्ष्मीनामधेयस्य दिनेशनामधेयस्य आर्थिकाभिवृद्ध्यर्थं शत्रुबाधानिवारणार्थं नष्टद्रव्यप्राप्त्यर्थं शिवगोत्रस्य सीतारामनामधेयस्य लक्ष्मीनामधेयस्य पूजितानामधेयस्य दीपिकानामधेयस्य उद्योगाभिवृद्ध्यर्थं स्वगृहप्राप्त्यर्थं मुद्रालगोत्रस्य श्रीनिवासनामधेयस्य पद्मानामधेयस्य सौम्यानामधेयस्य साईकिरण्नामधेयस्य सहकुटुम्बस्य सेवकलगोत्रस्य दुर्गाप्रसादनामधेयस्य सूर्यकल्याणनामधेयस्य रेश्मानामधेयस्य मेहर्कृष्णानामधेयस्य नष्टधनप्राप्त्यर्थं भवनिर्माणसिद्ध्यर्थं विद्याप्राप्त्यर्थं शाण्डिल्यगोत्रस्य इन्द्रानामधेयस्य वेणुनामधेयस्य अनन्तनामधेयस्य प्रतीचीनामधेयस्य मयूरानामधेयस्य ईशानामधेयस्य अश्विन्नामधेयस्य मार्गामियानामधेयस्य अष्टद्रव्यप्राप्त्यर्थं राजपुटगोत्रस्य वेङ्कटेश्वररावनामधेयस्य धन्विकश्रीनामधेयस्य सुप्रियानामधेयस्य परदेवतानुग्रहसिद्ध्यर्थं पैडबालगोत्रस्य भानुप्रकाशनामधेयस्य पुष्पलतानामधेयस्य अपूर्वानामधेयस्य कीर्तिनामधेयस्य कीर्तिनामधेयस्य सुस्थिर उद्योगप्राप्त्यर्थं विद्याभिवृद्ध्यर्थं सनातनगोत्रस्य पुष्टिनामधेयस्य सत्यवतीनामधेयस्य रविकुमारनामधेयस्य सरितानामधेयस्य अक्षयनामधेयस्य अश्वितानामधेयस्य सुनीलकुमारनामधेयस्य श्वेतानामधेयस्य रुद्विन्नामधेयस्य लक्ष्मीस्थिरप्राप्त्यर्थम् आरोग्याभिवृद्ध्यर्थं पराशरगोत्रस्य अरुणानामधेयस्य भूलाभसिद्ध्यर्थं स्वगृहप्राप्त्यर्थं मुदलालगोत्रस्य मधुसूदनामधेयस्य रमेनाथनामधेयस्य कीर्तिनामधेयस्य विवाहप्राप्त्यर्थम् अष्टद्रव्यप्राप्त्यर्थं ऋणविमोचनार्थं दानगारिगोत्रस्य राजूनामधेयस्य उषाराणीनामधेयस्य मानुषरानामधेयस्य विदेशीविद्याप्राप्त्यर्थं मुनगालगोत्रस्य राजेश्वरीनामधेयस्य मोहनकृष्णनामधेयस्य अष्टद्रव्यप्राप्त्यर्थं विद्याप्राप्त्यर्थं काश्यपगोत्रस्य कार्तिकनामधेयस्य अनुषानामधेयस्य आर्थिक अभिवृद्ध्यर्थं ऋणबाधाविमोचनार्थं सत्सन्तानप्राप्त्यर्थम् आरोग्यतासिद्ध्यर्थं गङ्गाधरगोत्रस्य श्रीनिवासनामधेयस्य अर्चनानामधेयस्य यशःप्राप्त्यर्थं पुत्रसन्तानप्राप्त्यर्थम् आरोग्याभिवृद्ध्यर्थं स्वतन्त्रगोत्रस्य वंशीधरनामधेयस्य भारतीनामधेयस्य अनघानामधेयस्य। शर्वाणि नामधेयस्य नष्टद्रव्यप्राप्त्यर्थं स्थिरव्यापाराभिवृद्ध्यर्थं रामानुजगोत्रस्य रामो नामधेयस्य राधिका नामधेयस्य प्रशान्त नामधेयस्य दुर्व्यसनानुमत्यर्थं देवलबलगोत्रस्य कुमार नामधेयस्य रमादेवी नामधेयस्य मनस्विनी नामधेयस्य मानस नामधेयस्य दुर्व्यसनानुमत्यर्थं कौणसगोत्रस्य वेङ्कटसीतारामाञ्जनेयलु नामधेयस्य वेङ्कटनागलक्ष्मी नामधेयस्य श्रीलक्ष्मी नामधेयस्य भूलाभसिद्ध्यर्थं श्रीवत्सगोत्रस्य वेङ्कटराजशेखर नामधेयस्य सुमवत्सला नामधेयस्य सुब्रह्मण्य प्रणीत नामधेयस्य नागवशिष्ठ नामधेयस्य विद्या आरोग्य ऐश्वर्याभिवृद्ध्यर्थम् उद्योगप्राप्त्यर्थं स्थानचलनप्राप्त्यर्थं साकेतगोत्रस्य राघवेन्द्र नामधेयस्य स्वाति नामधेयस्य हर्षराम नामधेयस्य द्रुपदराम नामधेयस्य सरस्वतम नामधेयस्य विद्या व्यापाराभिवृद्ध्यर्थं वैडबालगोत्रस्य सुरेश नामधेयस्य रमादेवी नामधेयस्य वैष्णवी नामधेयस्य कुशवंत साई नामधेयस्य आरोग्याभिवृद्ध्यर्थं भूलाभसिद्ध्यर्थं चेगोलगोत्रस्य वेङ्कटेश्वर नामधेयस्य वेङ्कटसुब्बम्म नामधेयस्य सुब्बारायुडु नामधेयस्य उषाराणि नामधेयस्य सुकन्या नामधेयस्य सुदर्शन नामधेयस्य विवाहप्राप्त्यर्थं विद्याप्राप्त्यर्थम् आरोग्य ऐश्वर्याभिवृद्ध्यर्थं काली कलपालगोत्रस्य अम्रेड् नामधेयस्य श्रीनाम नागलक्ष्मीदेवी नामधेयस्य ज्योतिनागवेङ्कटस्वरूप नामधेयस्य सौम्या नामधेयस्य चन्द्रनागसौम्य साई नैम्या नामधेयस्य साई सौम्या नामधेयस्य विवाहप्राप्त्यर्थं सन्तानप्राप्त्यर्थम् आर्थिकाभिवृद्ध्यर्थं पैडबालगोत्रस्य श्रीनिवास बोल्लि सत्यराजु नामधेयस्य लक्ष्मी नामधेयस्य आरोग्याभिवृद्ध्यर्थं न्यायस्थानविवादपरिष्कारसिद्ध्यर्थं स्थलविवादनिवृत्त्यर्थम् आर्थिकाभिवृद्ध्यर्थम् अजमेरगोत्रस्य रेखा नामधेयस्य श्याम नामधेयस्य अक्षत नामधेयस्य शरच्चन्द्र नामधेयस्य पूजा नामधेयस्य समृत नामधेयस्य ऐश्वर्य ऐरा नामधेयस्य ऐश्वर्याभिवृद्ध्यर्थम् आरोग्याभिवृद्ध्यर्थं शत्रुबाधा निवारणार्थं गण्ड्रलगोत्रस्य सूर्यबाबु नामधेयस्य विमलादेवी नामधेयस्य अरविन्दकुमार नामधेयस्य व्यवसायाभिवृद्ध्यर्थम् आर्थिकबाधानिवृत्त्यर्थं कंसगोत्रस्य श्यामला नामधेयस्य भूलाभसिद्ध्यर्थं काशीनाथलगोत्रस्य पवन नामधेयस्य गङ्गाभवानी नामधेयस्य सत्सन्तानप्राप्त्यर्थं अरिकलगोत्रस्य वेङ्कटकृष्णारेड्डि नामधेयस्य व्यापाराभिवृद्धि शैलजा नामधेयस्य पवन नामधेयस्य प्रणया नामधेयस्य व्यापार ऐश्वर्य आरोग्य प्राप्त्यर्थं सगृह प्राप्त्यर्थम् इस्लावद्गोत्रस्य जेतेन्द्रगोत्रस्य जयलक्ष्मी नामधेयस्य प्रीतम नामधेयस्य ऐश्वर्य आरोग्य विद्याप्राप्त्यर्थम् अनङ्कुलगोत्रस्य रमेश नामधेयस्य श्रीलक्ष्मी नामधेयस्य लेखनश्रुति नामधेयस्य धन्वन्त सूर्य आदित्य नामधेयस्य चर्मव्याधिनिवृत्त्यर्थं सर्वाभीष्टसिद्ध्यर्थं काश्यपगोत्रस्य वेङ्कटराव नामधेयस्य पद्मावती नामधेयस्य स्वाति नामधेयस्य विवाहप्राप्त्यर्थम् उद्योगप्राप्त्यर्थं गुण्टकुलगोत्रस्य वेङ्कटसत्य रामाराव नामधेयस्य वीरवेङ्कटसत्य नागमणि नामधेयस्य आरोग्याभिवृद्ध्यर्थम् अक्षन्तलगोत्रस्य लक्ष्मणस्वामी नामधेयस्य सरस्वती नामधेयस्य ममता नामधेयस्य रजनीश नामधेयस्य किबी नामधेयस्य राजशेखर नामधेयस्य नव्या नामधेयस्य नागराज नामधेयस्य शोभाराणी नामधेयस्य साईकृष्ण नामधेयस्य शिवकृष्ण नामधेयस्य उद्योग स्वगृह आरोग्यप्राप्त्यर्थं भारद्वाजगोत्रस्य हरीश नामधेयस्य रजनी नामधेयस्य वेङ्कटनागसाई तेज आर्याणि नामधेयस्य वेङ्कटनागसाई तेज ब्रह्माणि नामधेयस्य सुधीर नामधेयस्य शान्ता नामधेयस्य आर्थिक आरोग्य व्यापाराभिवृद्ध्यर्थं रमणलगोत्रस्य रविकान्त नामधेयस्य जयश्री नामधेयस्य जयन्त नामधेयस्य श्लोका नामधेयस्य तरुण नामधेयस्य उद्योगप्राप्त्यर्थं स्वगृहप्राप्त्यर्थं विवाहसिद्ध्यर्थं उपनाकुलगोत्रस्य वेङ्कटेश नामधेयस्य भारती नामधेयस्य किरणकुमार नामधेयस्य विवाहप्राप्त्यर्थं पैडपालगोत्रस्य बिमिल कुमार नामधेयस्य अरुणा नामधेयस्य वेङ्कटदुर्गाम्ब नामधेयस्य दर्शिनी नामधेयस्य प्रकाशराव नामधेयस्य पद्मावती नामधेयस्य आरोग्याभिवृद्ध्यर्थं विदेशी उद्योगप्राप्त्यर्थं नष्टद्रव्यप्राप्त्यर्थं कंसगोत्रस्य वासुदेवराव नामधेयस्य अनुराधा नामधेयस्य सर्वाभीष्टसिद्ध्यर्थं नाभिलगोत्रस्य आदिशेषी नामधेयस्य नागमणि नामधेयस्य मेघना नामधेयस्य सुरेशबाबु नामधेयस्य महालक्ष्मी नामधेयस्य विवाहप्राप्त्यर्थं रेचर्लगोत्रस्य करुणाकर नामधेयस्य पद्मजा नामधेयस्य सात्विक नामधेयस्य श्रीगुदी नामधेयस्य स्वगृहप्राप्त्यर्थं विवादपरिष्कारसिद्ध्यर्थं विद्याव्यापाराभिवृद्ध्यर्थं कंसगोत्रस्य प्रसन्नकुमार नामधेयस्य गीता नामधेयस्य अखिलकुमार नामधेयस्य विवाहप्राप्त्यर्थं मनोजकुमार नामधेयस्य व्यापाराभिवृद्ध्यर्थं संजय परिकटगोत्रस्य राजकुमार नामधेयस्य सरिता नामधेयस्य भरतकुमार नामधेयस्य जयंतकुमार नामधेयस्य सर्वाभीष्टसिद्ध्यर्थं జ్వాల ఉందా? జ్వాల ఉందా? కర్రలు ఉన్నాయా? పెట్టు. మార్కండేయ గోత్రస్య రామకృష్ణ నామధేయస్య పునీతా నామధేయస్య యశస్వినీ నామధేయస్య చెంచు చేతనా నామధేయస్య విద్యా ప్రాప్త్యర్థం స్వగృహ నిర్మాణ సిద్ధ్యర్థం పశువుల గోత్రస్య సోమకృష్ణ నామధేయస్య స్రవంతి నామధేయస్య వరుణ్ సాయి నామధేయస్య చేతన్ సాయి నామధేయస్య విద్యా ఐశ్వర్య ప్రాప్త్యర్థం. सुखजीवनसिद्ध्यर्थं पुनकशलगोत्रस्य पशुपतिनाथनामधेयस्य मौलिकानामधेयस्य दम्पत्योः अनुकूलतासिद्ध्यर्थं स्वतन्त्रकवचगोत्रस्य वंशीधरनामधेयस्य भारतीनामधेयस्य अनघानामधेयस्य शर्वाणिनामधेयस्य स्थिरव्यापाराभिवृद्ध्यर्थं परदेवतानुग्रहसिद्ध्यर्थं श्रीवत्सगोत्रस्य रामारावनामधेयस्य सन्न्यासमनामधेयस्य भानुमतीनामधेयस्य विवाहप्राप्त्यर्थम् उद्योगाभिवृद्ध्यर्थं भारद्वाजगोत्रस्य वेङ्कटशङ्करनामधेयस्य इन्दुमतीनामधेयस्य कौशिकनामधेयस्य कार्तिकनामधेयस्य सहकुटुम्बस्य कश्यपऋषिगोत्रस्य वेङ्कटेश्वरनामधेयस्य ज्योतिलक्ष्मीनामधेयस्य साई विशालनामधेयस्य उद्योगप्राप्त्यर्थं पौर्णिकुलगोत्रस्य श्रीनिवासनामधेयस्य नागेश्वरीनामधेयस्य सुब्बरामरेड्डिनामधेयस्य मन्तमनामधेयस्य स्वगृहप्राप्त्यर्थं विवादपरिष्कारसिद्ध्यर्थं उल्लुटगोत्रस्य रमेशनामधेयस्य यशोदानामधेयस्य शरच्चन्द्रनामधेयस्य विवाहप्राप्त्यर्थं नष्टद्रव्यप्राप्त्यर्थं माल्यवसन्तगोत्रस्य शान्तारानामधेयस्य महेश्वरीनामधेयस्य चैतन्यकृष्णनामधेयस्य योषितानामधेयस्य चिन्नमनामधेयस्य गणपतिरावनामधेयस्य सूर्यनामधेयस्य विवाहप्राप्त्यर्थं मार्कण्डेयगोत्रस्य सिंहाद्रिमल्लेकृष्णनामधेयस्य वेङ्कटेश्वरनामधेयस्य नागज्योतिनामधेयस्य विवाहप्राप्त्यर्थं त्रिशतगोत्रस्य नागेश्वरनामधेयस्य प्रभादेवीनामधेयस्य साईस्वरूपनामधेयस्य उद्योगाभिवृद्ध्यर्थं व्यापाराभिवृद्ध्यर्थं अष्टद्रव्यप्राप्त्यर्थं कविनिफलगोत्रस्य वेङ्कटरावनामधेयस्य दुर्गाभवानीनामधेयस्य मल्लेश्वरनामधेयस्य कनकदुर्गानामधेयस्य संहितानामधेयस्य धर्मदानामधेयस्य आर्थिक आरोग्य नूतनवाह प्राप्त्यर्थं नागेश्वरगोत्रस्य रमेशनामधेयस्य पूर्णिमानामधेयस्य विघ्नेशनामधेयस्य निधीशनामधेयस्य दम्पत्योः अनुकूलितासिद्ध्यर्थं विद्याप्राप्त्यर्थं प्रधानगोत्रस्य सूर्यप्रकाशनामधेयस्य मञ्जुलानामधेयस्य हासिनीनामधेयस्य हंसिकानामधेयस्य उद्योग ऐश्वर्य प्राप्त्यर्थं गुणबाधानिवृद्ध्यर्थं विद्याभिवृद्ध्यर्थं गौतमगोत्रस्य नागवेङ्कटबालमुरलीकृष्णनामधेयस्य इन्द्रानामधेयस्य अनन्तवेङ्कटसत्यकामेश्वर साई अरविन्दनामधेयस्य नागवेङ्कटराघव तन्मयी राघव रागतन्मयी नामधेयस्य उद्योगप्राप्त्यर्थम् उन्नतविद्याप्राप्त्यर्थम् असनीडगोत्रस्य कोटेश्वरनामधेयस्य श्रीदेवीनामधेयस्य साईकृष्णनामधेयस्य कृतिनामधेयस्य विवाहप्राप्त्यर्थं श्रीषट्गोत्रस्य पद्मनाथरामनामधेयस्य सन्ध्याराणनामधेयस्य सूरजफणि साई नीलकण्ठ राघवेन्द्रगुप्तानामधेयस्य ललिता रागसुधानामधेयस्य पद्मावतीनामधेयस्य सुवर्चलालक्ष्मीनामधेयस्य व्यापार आरोग्य विद्याप्राप्त्यर्थं बुधनकुलगोत्रस्य लक्ष्मीसन्धूतनामधेयस्य नितीशनामधेयस्य स्वगृहप्राप्त्यर्थम् ऐश्वर्याभिवृद्ध्यर्थं पराशरगोत्रस्य पार्थसारथनामधेयस्य रमादेवीनामधेयस्य मौनिकानामधेयस्य लक्ष्मीश्रीकान्तनामधेयस्य ऐश्वर्याभिवृद्ध्यर्थं सिद्धिमल्लगोत्रस्य करुणाधनामधेयस्य जयन्तीनामधेयस्य विहारनामधेयस्य संस्कृतिनामधेयस्य विद्या आरोग्य ऐश्वर्याभिवृद्ध्यर्थं काश्यपगोत्रस्य सत्यरमेशनामधेयस्य सुनीतानामधेयस्य सात्विकेयनामधेयस्य लक्ष्मीहासिनीनामधेयस्य सहकुटुम्बस्य वर्तसगोत्रस्य कनकदुर्गानामधेयस्य आरोग्यप्राप्त्यर्थं मल्लबादलगोत्रस्य नेत्रावतीनामधेयस्य यशस्विनीनामधेयस्य सहकुटुम्बस्य यलनामऋषिगोत्रस्य वसुदेवनामधेयस्य भाग्यलक्ष्मीनामधेयस्य अभिनवनामधेयस्य लक्ष्मीप्रसन्ननामधेयस्य सहकुटुम्बस्य अरुणमहर्षिगोत्रस्य रमेश विजयसुन्दरनामधेयस्य पुष्पावतीनामधेयस्य सहकुटुम्बस्य मार्कण्डेयगोत्रस्य शङ्करयनामधेयस्य श्रीकान्तनामधेयस्य चामुण्डेश्वरीनामधेयस्य सिंहारिकानामधेयस्य वरुणनामधेयस्य स्वगृह स्थिर व्यापाराभिवृद्ध्यर्थं परदेवतानुग्रहसिद्ध्यर्थं विप्रलगोत्रस्य अमरनाथनामधेयस्य उषानामधेयस्य मनोभीष्टसिद्ध्यर्थं वैडपालगोत्रस्य हेमन्तकुमारनामधेयस्य सत्यवेणिनामधेयस्य साई स्वातिनामधेयस्य दिव्यवाणिनामधेयस्य शत्रुबाधानिवारणार्थं जम्बुवृक्षगोत्रस्य रामारजनामधेयस्य विजयलक्ष्मीनामधेयस्य साईचरणामधेयस्य आर्थिकविद्याप्राप्त्यर्थं रेचर्लगोत्रस्य ईश्वरेणामधेयस्य ईश्वरनामधेयस्य कल्याणनामधेयस्य हेमन्तनामधेयस्य भूविवादपरिष्कारसिद्ध्यर्थं भूलाभार्थं विद्याप्राप्त्यर्थम् आरोग्याभिवृद्ध्यर्थं वैडमानगोत्रस्य पट्टयनामधेयस्य कुमारीनामधेयस्य गौतमीनामधेयस्य विवाह प्राप्त्यर्थं परीक्षासु प्रथमश्रेण्या उत्तीर्णतासिद्ध्यर्थं मदनकुलगोत्रस्य नाग हनुम नागदुर्ग रामकिरणामधेयस्य वीरवेङ्कटभट्टश्रीदिव्यनामधेयस्य सहस्रवीर वेङ्कट अक्षज्ञ धृतीनामधेयस्य शैलश्रीवीरवेङ्कटनाग इशिताकृष्णनामधेयस्य स्वगृहप्राप्त्यर्थम् आरोग्यतासिद्ध्यर्थं दृष्टिनिवारणार्थं विद्या उद्योगाभिवृद्ध्यर्थं वीरगोत्रस्य सुनीतानामधेयस्य विनीतानामधेयस्य विनीशानामधेयस्य मनीषानामधेयस्य विशिष्टगोत्रस्य कृष्णमूर्तिनामधेयस्य नागेश्वरीनामधेयस्य अय्यप्पनामधेयस्य देवीनामधेयस्य महितस्य राघवेन्द्रनामधेयस्य कनकराघव कार्तिकेयनामधेयस्य सहकुटुम्बस्य भारद्वाजगोत्रस्य श्रीनिवासरावशर्मनामधेयस्य हरिहरवरलक्ष्मीनामधेयस्य नागसञ्जयनामधेयस्य नागसिद्धार्थनामधेयस्य सहकुटुम्बस्य गौतमसगोत्रस्य कृष्णशर्मनामधेयस्य नागवेङ्कटरत्ननामधेयस्य रामसुधाकरनामधेयस्य वैष्णवीनामधेयस्य हनूनामधेयस्य सहकुटुम्बस्य कौणसगोत्रस्य रवीन्द्रनामधेयस्य सुमतीनामधेयस्य स्वरूपनामधेयस्य सहकुटुम्बस्य शरच्चन्द्रालगोत्रस्य रवीनामधेयस्य गुणवतीनामधेयस्य चेतन्नामधेयस्य ऐश्वर्य आरोग्याभिवृद्ध्यर्थं अक्षन्तलगोत्रस्य विजयकुमारनामधेयस्य नागलक्ष्मीनामधेयस्य ग्रीष्मानामधेयस्य गृहप्राप्त्यर्थं विवाहसिद्ध्यर्थं कुटुम्बारोग्यतासिद्ध्यर्थं शाण्डिल्यगोत्रस्य विजयकुमारनामधेयस्य श्रुतीनामधेयस्य समृद्धिनामधेयस्य सौमित्रीनामधेयस्य सर्वाभीष्टसिद्ध्यर्थं सौम्यगोत्रस्य मौनिकानामधेयस्य नीरजानामधेयस्य ऋतिकानामधेयस्य निहारिकानामधेयस्य विवाहप्राप्त्यर्थं परदेवतानुग्रहसिद्ध्यर्थं कौंसगोत्रस्य वेङ्कटरमणनामधेयस्य पद्मावतीनामधेयस्य आदित्य श्रीमन्नारायणनायनामधेयस्य आण्डा श्री वैष्णवी लक्ष्मी गायत्री नामधेयस्य उन्नतविद्याप्राप्त्यर्थम् आर्थिक ऐश्वर्याभिवृद्ध्यर्थं भारद्वाजगोत्रस्य श्रीनिवासनामधेयस्य उमानागमाधुरी नामधेयस्य सर्वज्ञनामधेयस्य अनन्यानामधेयस्य ऐश्वर्य आरोग्य विद्याभिवृद्ध्यर्थं हरिषट्लगोत्रस्य सत्यनारायणनामधेयस्य वरलक्ष्मीनामधेयस्य वेङ्कटसत्यवीरभद्र विनीतनामधेयस्य षण्मुखशपथादि सुब्रह्मण्यनामधेयस्य वीरवेङ्कटसत्यशिवमहि नामधेयस्य विद्याप्राप्त्यर्थं व्यापाराभिवृद्ध्यर्थं उन्नत उद्योगप्राप्त्यर्थम् ऐश्वर्याभिवृद्ध्यर्थं गौतमगोत्रस्य शेषसत्यनारायणनामधेयस्य सीतादेवीनामधेयस्य विश्वनाथगौतमनामधेयस्य आरोग्याभिवृद्ध्यर्थं विवाहप्राप्त्यर्थं कौणसगोत्रस्य शेषशायु शिवरामप्रसादनामधेयस्य श्रीविद्यानामधेयस्य अनन्तशर्वाणनामधेयस्य शरवणश्रीकरनामधेयस्य विद्या आरोग्याभिवृद्ध्यर्थं बालात्रयगोत्रस्य वीराचार्यनामधेयस्य शैलजानामधेयस्य रोहित अश्विनीनामधेयस्य ऋत्विकानामधेयस्य धवलिकानामधेयस्य विवाहप्राप्त्यर्थम् आरोग्याभिवृद्ध्यर्थं ताक्षक ऋषिगोत्रस्य सुरेशनामधेयस्य सर्वाभीष्टसिद्ध्यर्थं श्यामकौलगोत्रस्य पद्मावतीनामधेयस्य रवीन्द्रनाथरेड्डिनामधेयस्य स्थिरास्ति विवादपरिष्कारसिद्ध्यर्थं विवाहप्राप्त्यर्थं राज्यकार्येषु आनुकूल्यतासिद्ध्यर्थं पस्मिनीगोत्रस्य वेङ्कटरामरेड्डिनामधेयस्य निर्मलानामधेयस्य कीर्तिप्रियानामधेयस्य मानसप्रियानामधेयस्य सर्वाभीष्टसिद्ध्यर्थम् उत्तमगोत्रस्य बन्नरेड्डिनामधेयस्य श्रीरदानामधेयस्य उदितानामधेयस्य अरविन्दरेड्डिनामधेयस्य विद्या ऐश्वर्याभिवृद्ध्यर्थं व्यापाराभिवृद्ध्यर्थं नवलगोत्रस्य नित्यमहेश्वरनामधेयस्य चन्द्रकलानामधेयस्य श्रीसूर्यतेजानामधेयस्य योधानन्दनामधेयस्य व्यापाराभिवृद्ध्यर्थं स्थिर उद्योग प्राप्त्यर्थम् आनुकूल्यतासिद्ध्यर्थं पस्मिलेट्गोत्रस्य साईकुमारनामधेयस्य अनीशानामधेयस्य निखिलकुमारनामधेयस्य मौनिकानामधेयस्य अखिलकुमारनामधेयस्य विवाहप्राप्त्यर्थम् आरोग्याभिवृद्ध्यर्थं विदेशीयानसिद्ध्यर्थं सहृदसगोत्रस्य कमलादेवीनामधेयस्य लक्ष्मीनरसिंहरावनामधेयस्य गायत्री शिरीषानामधेयस्य प्रणवनामधेयस्य प्रजक्तानामधेयस्य सहकुटुम्बस्य कौणसगोत्रस्य कौशिकनाथनामधेयस्य विजयलक्ष्मीनामधेयस्य अदित्रीनामधेयस्य अभिरामनामधेयस्य अखिलानामधेयस्य शत्रुबाधानिवारणार्थं विवादपरिष्कारसिद्ध्यर्थम् आनुकूल्यतासिद्ध्यर्थं नागलगोत्रस्य सिंहाद्रि अप्पलनायुडुनामधेयस्य श्रीदेवीनामधेयस्य अजयकुमारनामधेयस्य षण्मुखानामधेयस्य विद्याप्राप्त्यर्थम् ऐश्वर्याभिवृद्ध्यर्थं ऋणबाधानिवृत्त्यर्थं वैडपालगोत्रस्य बेबी सरोजिनीनामधेयस्य कावेरी श्री साई अञ्जनी नामधेयस्य गीतावाणीनामधेयस्य सहकुटुम्बस्य सर्वेषां भक्तजनानां नानागोत्राणां नानानामधेयानां सर्वेषां सुखजीवनसिद्ध्यर्थम् ऐश्वर्याभिवृद्ध्यर्थे राज्यवश्यार्थे आयुष्याभिवृद्ध्यर्थे ऐश्वर्याभिवृद्ध्यर्थे अपमृत्युदोष निवारणद्वारा सर्वेषां सुखजीवनसिद्ध्यर्थं मनोभीष्टसिद्ध्यर्थं विद्यार्थीनां विद्याकार्येषु सकल प्रतिबन्धकनिवृत्त्यर्थं ऋणार्थीनां ऋणविमोचनार्थम् ऐश्वर्याभिवृद्ध्यर्थं साङ्गसपर्वार श्री महाकाली महालक्ष्मी महासती स्वरूपिणी ललिता त्रिपुरन्दरी देवता दण्डनाथिनी दण्डनाथ श्री वाराहि देवता प्रीत्यर्थं यथाशक्ति पञ्चपदपद प्रदोषपूजां करिष्ये। వాసన చూసి వెనకకు వేసుకోండి. ఉత్తిష్టంతో భూతపిశాచాః ఏతే భూమిభారకాः ఏతే శామవిరోధేన బ్రహ్మకర్మ సమారభే ప్రాణాయామే వినియోగः. ప్రాణాయామం వేసేసుకున్నాక ప్రాణాయామం అంగుళ్యాగ్రంథ నిష్పీడ్యం నిష్పీడ్యం భావనాశనం ప్రాణాయామమిదం ప్రోక్తం ఋషిభిः పరికల్పితం యోదేవస్మాకం యోధర్మాధిగోధరాः ప్రేరయేత్తస్యేద్భర్గः తద్వరేణ్యం ఉపాస్మహే. మమ అనుకోండి ఉపాతతక్షయ ద్వారా శ్రీ పరమేశ్వరముద్దిశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభే శోభనే ముహూర్తే మహావిష్ణురాజ్ఞజ ప్రవర్తమానస్య అద్య బ్రహ్మణः ద్వితీయపరార్ధే శ్వేతవరాహకల్పే దైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే మేరోర్దక్షిణదిగ్భాగే శ్రీశైలస్య వాయవ్యప్రదేశే కృష్ణాగోదావర్యోः మధ్యదేశే వాచస్పతి వైదిక సంస్థాపన కార్యాలये సమస్తదేవతా బ్రాహ్మణ హరిహర గురుచరణ సన్నిధౌ అస్మన్వర్తమానేన। व्यावहारिक चान्द्रमानेन स्वस्ति श्री क्रोधिनाम संवत्सरे उत्तरायणे ग्रीष्मर्तौ आषाढमासे शुक्लपक्षे चतुर्थ्यां तिथौ सौम्यवासरे शुभवासरे शुभनक्षत्रे शुभयोग शुभकरण एवं गुणविशेषणविशिष्टायां शुभतिथौ श्रीपरमेश्वरमुद्दिश्य శ్రీపరమేశ్వర ప్రాతకాల తిథి చవితి వృద్ధి వచ్చింది. అందుకే నవరాత్రులు 10 అయ్యాయి ఈసారి. తిథులు పెరిగాయి, పోయిన పక్షంలో తగ్గాయి కదా. ఇవాళ ప్రాతకాలానికి ఉంది. శుభతిథౌ శ్రీపరమేశ్వరముద్దిశ్య శ్రీపరమేశ్వర ప్రీత్యర్థం సర్వేషాం భక్తజనానాం నానాగోత్రాణాం భారద్వాజగోత్రస్య నారాయణరావు శర్మ నామధేయస్య ధర్మపత్ని శోభా నామ ధర్మపత్ని సమేతస్య సహకుటుంబస్య పసుపులేడి గోత్రస్య సాయి కుమార్ నామధేయస్య అనీషా నామధేయస్య నిఖిల్ కుమార్ నామధేయస్య మౌలికా నామధేయస్య అఖిల్ కుమార్ నామధేయస్య సహకుటుంబస్య శాండిల్యస గోత్రస్య విజయ్ కుమార్ నామధేయస్య శృతి నామధేయస్య సమృద్ధి నామధేయస్య సౌమిత్ర నామధేయస్య సునీల్ నామధేయస్య సౌమ్య నామధేయస్య సహకుటుంబస్య కాశ్యపగోత్రస్య శ్రీరామ శర్మ నామధేయస్య రాజ్య నాగలక్ష్మి నామధేయస్య తేజ ఫణి విఖ్యాత్ నామధేయస్య సహకుటుంబస్య శ్యామకులగోత్రస్య పద్మావతి నామధేయస్య రవీంద్రనాథ్ రెడ్డి నామధేయస్య సహకుటుంబస్య ఆయుష్యాభివృద్ధ్యర్థం సర్వేషాం భక్తజనానాం సుఖజీవనసిద్ధ్యర్థం ఐశ్వర్యాభివృద్ధ్యర్థం ఆరోగ్యాభివృద్ధ్యర్థం శత్రునాశనార్థం రాజ్యవశ్యార్థం సర్వాభీష్టసిద్ధ్యర్థం పరదేవత మహాకాళీ మహాలక్ష్మి మహాసరస్వతి స్వరూపిణి శ్రీ లలితా త్రిపురసుందరీ దేవత దండనాథ శ్రీ వారాహి దేవత అనుగ్రహ సిద్ధ్యర్థం యథాశక్తి మూలమంత్ర సహిత శ్రీ వారాహి సహస్రనామ హవనం కరిష్యే. ఆగచ్చంత మహాభాగా. అయ్యా మీరు నెయ్యి తీసుకోండి, కింద ఉన్న చిన్నదాంతో మిగతా వాళ్ళందరూ కూడా ద్రవ్యం నెయ్యి తీసుకోండి, అది ధాన్యాలు తీసుకోండి. అది తర్వాత దద్దోజనమా అదే హవనం, అది ఏది ఉంటే అదే అది దాని మీద చుక్క నెయ్యి వేయండి వాళ్ళ ధాన్యాల మీద, ప్రతి పదార్థం మీద. నెయ్యి లేదా స్వామి దాంట్లో, మీ దాంట్లో? ఇది దాంట్లో పోసేసేయండి, కరుగుతుంది. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్ ఓతిభిస్సీదసాదనగ్స్వాహా. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్ ఓతిభిస్సీదసాదనగ్స్వాహా. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్ ఓతిభిస్సీదసాదనగ్స్వాహా. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్ ఓతిభిస్సీదసాదనగ్స్వాహా. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్ ఓతిభిస్సీదసాదనగ్స్వాహా. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్ ఓతిభిస్సీదసాదనగ్స్వాహా. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్ ఓతిభిస్సీదసాదనగ్స్వాహా. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్ ఓతిభిస్సీదసాదనగ్స్వాహా. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్ ఓతిభిస్సీదసాదనగ్స్వాహా. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్ ఓతిభిస్సీదసాదనగ్స్వాహా. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్ ఓతిభిస్సీదసాదనగ్స్వాహా. శ్రీమహాగణాధిపతయ ఇమాని నమః. ओम नमोऽस्तु देवी वाराहि जयंकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवतः प्रिये। साङ्गसपर्वार वाराहि देव्यै नमः। सहस्रनाम ओम। తర్వాత లైవ్ ఉండేటప్పుడు అప్పుడు చేస్తాం. అదే క్లారిటీ ఉంది కానీ. ఓం అహ్యై నమః స్వాహా. ఓం వామన్యై నమః స్వాహా. ఓం వామాయై నమః స్వాహా. ఓం బగళాయై నమః స్వాహా. ఓం వాసవ్యై నమః స్వాహా. ఓం వసవే నమః స్వాహా. ఓం వైదేహ్యై నమః స్వాహా. ఓం వీరసువే నమః స్వాహా. ఓం బాలాయై నమః స్వాహా. ఓం వరదాయై నమః స్వాహా. ఓం విష్ణువల్లభాయై నమః స్వాహా. ఓం వందితాయై నమః స్వాహా. ఓం వసుధాయై నమః స్వాహా. ఓం వశ్యాయై నమః స్వాహా. ఓం వ్యాప్తాస్యాయై నమః స్వాహా. ఓం వంచిన్యై నమః స్వాహా. ఓం బలాయై నమః స్వాహా. ఓం వసుధాయై నమః స్వాహా. ఓం వసుంధరాయై నమః స్వాహా. ఓం వీతిహోత్రాయై నమః స్వాహా. ఓం వీతరాగాయై నమః స్వాహా. ఓం విహాయస్యై నమః స్వాహా. ఓం సర్వాయై నమః స్వాహా. ఓం ఖణిప్రియాయై నమః స్వాహా. ఓం కామ్యాయై నమః స్వాహా. ఓం కమలాయై నమః స్వాహా. ఓం కాంచన్యై నమః స్వాహా. ఓం రమాయై నమః స్వాహా. ఓం ధూమ్రాయై నమః స్వాహా. ఓం కపాలిన్యై నమః స్వాహా. ఓం వామాయై నమః స్వాహా. ఓం కురుకుళ్ళాయై నమః స్వాహా. ఓం కళావత్యై నమః స్వాహా. ఓం యామ్యాయై నమః స్వాహా. ఓం ఆగ్నేయ్యై నమః స్వాహా. ఓం ధరాయై నమః స్వాహా. ఓం ధన్యాయై నమః స్వాహా. ఓం ధర్మిణ్యై నమః స్వాహా. ఓం ధ్యానిన్యై నమః స్వాహా. ఓం ధ్రువాయై నమః స్వాహా. ఓం ధృత్యై నమః స్వాహా. ఓం లక్ష్మీ నమః స్వాహా. ఓం జయాయై నమః స్వాహా. ఓం తుష్ట్యై నమః స్వాహా. ఓం శక్త్యై నమః స్వాహా. ఓం మేధాయై నమః స్వాహా. ఓం తపస్విన్యై నమః స్వాహా. ఓం వేదసే నమః స్వాహా. ఓం జయాయై నమః స్వాహా. ఓం కృత్యై నమః స్వాహా. ఓం కాంత్యై నమః స్వాహా. ఓం స్వాహాయై నమః స్వాహా. ఓం శాంత్యై నమః స్వాహా. ఓం దవాయై నమః స్వాహా. ఓం రత్యై నమః స్వాహా. ఓం లజ్జాయై నమః స్వాహా. ఓం మత్యై నమః స్వాహా. ఓం స్మృత్యై నమః స్వాహా. ఓం నిద్రాయై నమః స్వాహా. ఓం తంత్రాయై నమః స్వాహా. ఓం గౌర్యై నమః స్వాహా. ఓం శివాయై నమః స్వాహా. ఓం చండ్యై నమః స్వాహా. ఓం దుర్గాయై నమః స్వాహా. ఓం అభయాయై నమః స్వాహా. ఓం భీమాయై నమః స్వాహా. ఓం భాషాయై నమః స్వాహా. ఓం భామాయై నమః స్వాహా. ఓం భయానకాయై నమః స్వాహా. ఓం భూదారాయై నమః స్వాహా. ఓం భజహాయై నమః స్వాహా. ఓం భైరవే నమః స్వాహా. ఓం భైరవ్యై నమః స్వాహా. ఓం భంగరాయై నమః స్వాహా. ఓం భక్త్యై నమః స్వాహా. ఓం ఘుర్ఘురాయై నమః స్వాహా. ఓం ఘోషణాయై నమః స్వాహా. ఓం ఘోరాయై నమః స్వాహా. ఓం ఘోషణ్యై నమః స్వాహా. ఓం ఘోణసంయుతాయై నమః స్వాహా. ఓం ఘనాయై నమః స్వాహా. ఓం అఘనాయై నమః స్వాహా. ఓం ఘర్ఘరాయై నమః స్వాహా. ఓం ఘోణయుక్తాయై నమః స్వాహా. ఓం అఘనాశిన్యై నమః స్వాహా. ఓం పూర్వస్థితాయై నమః స్వాహా. ఓం ఆగ్నేయస్థితాయై నమః స్వాహా. ఓం యాతుస్థితాయై నమః స్వాహా. ఓం యామ్యస్థితాయై నమః స్వాహా. ఓం వాయవ్యస్థితాయై నమః స్వాహా. ఓం ఉత్తరస్థితాయై నమః స్వాహా. ఓం వారుణస్థితాయై నమః స్వాహా. ఓం ఈశానస్థితాయై నమః స్వాహా. ఓం ఊర్ధ్వస్థితాయై నమః స్వాహా. ఓం అధస్థితాయై నమః స్వాహా. ఓం పృష్ఠగాయై నమః స్వాహా. ఓం దక్షగాయై నమః స్వాహా. ఓం అగ్రగాయై నమః స్వాహా. ఓం వామగాయై నమః స్వాహా. ఓం హృద్గాయై నమః స్వాహా. ఓం నాభిగాయై నమః స్వాహా. ఓం నమో దేవ్యై మహాదేవ్యై శివాయై సతతం నమః. నమః ప్రకృత్యై భద్రాయై నియతాః ప్రణతాస్మతాం. దుర్గే స్మృతా హరసి భీతిమశేషజంతోః స్వస్థై స్మృతా మతిమతీవ శుభాం దదాసి. दारिद्र्य दुःख भयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। श्री माता महाराज्ञी की जयमंगलम। ओम अपवित्रः पवित्रो वा सर्वावस्थांगतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षः। हस्तं प्रक्षाल्य आचम्य ओम केशवाय स्वाहा, ओम नारायणाय स्वाहा, ओम माधवाय स्वाहा, ओम गोविंदाय नमः, ओम विष्णवे नमः, ओम मधुसूदनाय नमः, ओम त्रिविक्रमाय नमः, ओम वामनाय नमः, ओम श्रीधराय नमः, ओम हृषीकेशाय नमः, ओम पद्मनाभाय नमः, ओम दामोदराय नमः, ओम संकर्षणाय नमः, ओम वासुदेवाय नमः, ओम प्रद्युम्नाय नमः, ओम अनिरुद्धाय नमः, ओम पुरुषोत्तमाय नमः, ओम अधोक्षजाय नमः, ओम नारसिंहाय नमः, ओम अच्युताय नमः, ओम जनार्दनाय नमः, ओम उपेन्द्राय नमः, ओम हरये नमः, ओम श्रीकृष्णाय नमः, श्री कृष्ण परब्रह्मणे नमो नमः। त्रिराचामेत। మన నక్షత్రహారతి రెడీ చేశారా? ఒత్తులు నూనె గిన్నెలో వేసి వాళ్ళకి ఇచ్చేసి కింద పళ్ళే ఉండాలి. ఇక్కడ ఉన్నవారంతా మమ అనుకోండి. సర్వేషాం మహాజనానాం ఉపాత్త సమస్త దురితక్షయ ద్వారా శ్రీ పరమేశ్వరముద్దిశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్యాద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్వేతవరాహ కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే भारतवर्षे भरतखंडे मेरोर दक्षिण दिग्भागे श्रीशैलस्य वायव्य प्रदेशे कृष्णा गोदावर्योर्मध्य देशे भाग्यनगरे ईशान्यशोभना वाचस्पति वैदिक संस्थापने श्री महाकामेश्वरांकनिलया महाकामेश्वर्यंबा श्रीचक्रनगर साम्राज्ञी राजराजेश्वरी ब्रह्म विद्या श्री महात्रिपुर सुंदरी दिव्यचरण सन्निधौ समस्त देवता ब्राह्मण हरिहर गुरुचरण सन्निधौ च अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री प्रभवादि षष्टि संवत्सराणां मध्ये स्वस्ति श्री चान्द्रमान श्री क्रोधिनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ आषाढमासे चतुर्थ्यां तत्काल पंचम्यां सौम्यवासरे मखा नक्षत्रे शुभयोगे शुभकर्ण एवं गुणविशेषण विशिष्टायां शुभतिथौ श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थम। धर्मपत्नी समेतस्य सहकुटुंबस्यायुष्याभिवृद्ध्यर्थं अंदरू मम अनुकोंडम्मा। सहकुटुंबस्य सर्वेषां वाचस्पति वैदिक संस्थापनं द्वारा अस्माभिः अस्मिन् क्रोधिनाम संवत्सर आषाढमासे क्रियमाणः श्री वाराही नवरात्र महोत्सव संकल्पकर्तॄणां वाचस्पति वैदिक संस्थापन महाराजपोषकाणां शाश्वत पोषकाणां नित्य पोषकाणां सहायकानां आचार्य ब्रह्मादि ऋत्विक् परिवारकाणां ऋत्विजानां पाचक परिचारकादीनां सर्वेषां नानागोत्राणां नानानामधेयानां सहकुटुम्बानां क्षेमस्थैर्य धैर्यवीर्य विजय अभय आयुरारोग्य ऐश्वर्यलाभार्थं धर्मार्थ काम मोक्ष चतुर्विध पुरुषार्थ फल सिद्ध्यर्थं इष्टकाम्यार्थ सिद्ध्यर्थं सकलविध मनोवांछा फल सिद्ध्यर्थं सर्वेषां संकल्पकर्तॄणां श्री महात्रिपुर सुंदरी अनुग्रह प्रसाद सिद्ध्यर्थं इच्छाशक्ति स्वरूपिणी महात्रिपुर सुंदरी प्रसाद सिद्ध्यर्थं मंत्रिणी ज्ञानशक्ति स्वरूपिणी श्री राजश्यामलांबिकानुग्रह प्रसाद सिद्धि द्वारा अखंड प्रज्ञापाटव मेधाभिवृद्ध्यर्थं श्री देवदेव्याः क्रियाशक्ति स्वरूपिणी दंडनाथा श्री वाराही देवदेव्याः अनुग्रह प्रसाद सिद्धि द्वारा सर्वेषां संकल्पकर्तॄणां महाजनानां भूगृहलाभार्थं भूगृह संबंध विवाद परिष्कारार्थं न्यायस्थानांतर्गत समस्त विवाद परिष्कारार्थं समस्त कामक्रोध लोभ मोह मदमात्सर्यादि अंतःशत्रूणां सकल विघ्नकरणादि बहिःशत्रूणां निर्मूलनार्थं समस्त जीवन प्रतिबंधक निवारणार्थं చింతిత మనోరథాః పరిపూర్ణతా సిద్ధ్యర్థం. ఎవరెవరికి ఏ రకమైనటువంటి ధర్మబద్ధములైన కోరికలు తీరాలో వాటిని స్మరించుకోండి ఎవరికి వారు. సర్వేషాం చింతిత ధర్మ మనోరథాః పరిపూర్ణతా సిద్ధ్యర్థం దుస్వప్న దోష నివారణార్థం శ్రీ వారాహి అనుగ్రహ ప్రసాద సిద్ధి ద్వారా ఇహ జన్మని జన్మాంతరకృత మహాపాతకోపపాతకాది సమస్త పాపక్షయార్థం విమల విజ్ఞాన ప్రాప్త్యర్థం అఖండ భక్తి జ్ఞాన వైరాగ్య సంప్రాప్త్యర్థం సమస్త భూమండలే విశ్వశాంతి మూలాధార గోబ్రాహ్మణ వేద సంరక్షణార్థం సమస్త భూమండల స్థిత పరిపాలకానాం యథా న్యాయ పరిపాలనార్థం సర్వేషాం మహాజనానాం ప్రాణికోటి పశుబాహుళ్య సహిత సమస్త మహాజనానాం సర్వదా శాంతిమయ సౌభాగ్యమయ ఆయుష్యమయ ఆరోగ్యమయ ఆనందమయ ఐశ్వర్యమయ విజ్ఞానమయ సుఖజీవన సిద్ధ్యర్థం సర్వేషాం ఇహ జన్మని జన్మాంతరకృత మహాపాతకోపపాతకాది సమస్త పాపక్షయార్థం అస్మాభిః క్రియమాణా శ్రీ లలితా త్రిపుర సుందరి దివ్య చరణ సన్నిధౌ క్రియమాణ లలితా త్రిపుర సుందర్యాః దండనాయకి దండనాథ శ్రీ వారాహి నవరాత్ర మహోత్సవాంగత్వేన పంచమ దివసే ప్రదోషకాలే పంచమీ తిథియుక్త మహా పర్వణి పుణ్యతిథౌ పూర్ణతిథౌ సర్వేషాం సంకల్పకర్తॄణాం వారాహి అనుగ్రహ ప్రసాద సిద్ధ్యర్థం యథా సమస్త విశ్వ సంరక్షణార్థం విశేష శ్రీ సూక్త పూజా విధాన షోడశోపచార పూజా పూర్వక అష్టోత్తర సహస్రాధిక పద్మపుష్పైః వారాహి అష్టోత్తర శతనామార్చన సహిత లలితా సహస్రనామ స్తోత్ర పారాయణ పూర్వక విశేష పంచమీ ఆరాధనం కరిష్యే. రామారెడ్డి గారు మాట్లాడారు దయచేసి. ఓం హ్రీంకారాసన గర్భిత నలశిఖాం సౌః క్లీం కళాం బిభ్రతీం సౌవర్ణాంబరధారిణీం వరసుధాధౌతాం త్రినేత్రోజ్వలాం వందే పుస్తకపాశమంకుశధరాం స్రగ్భూషితాముజ్వలాం త్వాం గౌరీం త్రిపురాం పరాత్పరకళాం శ్రీచక్ర సంచారిణీ. ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః. ఓం నమోస్తు దేవి వారాహి జయైంకార స్వరూపిణి జపిత్వా భూమి రూపేణ నమో భగవతః ప్రియే జయక్రోడాస్తు వారాహి దేవీ త్వాంచ నమామ్యహం జయ వారాహి విశ్వేశి ముఖ్యవారాహి తే నమః ముఖ్యవారాహి వందే త్వాం అంధే అంధిని తే నమః సర్వదుష్ట ప్రదుష్టానాం వాక్స్తంభనకరే నమః నమస్తంభిని స్తంభే త్వాం జృంభే జృంభిణి తే నమః రుంధే రుంధిని వందే త్వాం నమో దేవీ తు మోహిని స్వభక్తానాం హి సర్వేషాం సర్వకామప్రదే నమః బాహ్వోస్తంభకరే వందే చిత్తస్తంభనితే నమః చక్షుస్తంభిని త్వాం ముఖ్యస్తంభిని తే నమో నమః జగత్స్తంభిని వందే త్వాం జిహ్వస్తంభనకారిణి స్తంభనం కురు శత్రూణాం కురు మే శత్రునాశనం శీఘ్రం వశ్యం చ కురుతే యోగ్నౌ వాచాత్మికే నమః. चतुष्टय रूपे त्वां शरणं सर्वदा भजे। होमात्मके भड्रूपेण जय आद्यानने शिवे। देहि मे सकलान् कामान् वाराही जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। इदमाद्याननास्तोत्रं सर्वपापविनाशनं पठेद्यः सर्वदा भक्त्या पातकैर्मुच्यते तथा। लभन्ते शत्रवो नाशं दुःखरोगापमृत्यवः। महदायुष्यमाप्नोति अलक्ष्मीर्नाशमाप्नुयात्। ओम अथ ध्यानम्। तारे तारिणि विश्वजननी तारे तारिणि देवी विश्वजननी प्रौढ़ प्रतापान्विते। तारे दिक्षु विपक्ष यक्षदलिनी वाचाचला वारुणी। लक्ष्मीकारिणि कीर्तिधारिणि महासौभाग्य संदायिनी। रूपं देहि यशश्च सततं वश्यं जगत्यावृतम्। ओम ऐं ग्लौं ऐं ओम नमो भगवते वार्ताली वार्ताली वाराही वाराही वराहमुखि वराहमुखि ऐं ग्लौं ऐं अंधे अंधिनि नमः रुंधे रुंधिनि नमः जंभे जंभिनि नमः मोहे मोहिनि नमः स्तंभे स्तंभिनि नमः ऐं ग्लौं ऐं सर्वदुष्ट प्रदुष्टानां सर्ववाक्चित्तचक्षुर्मुखगति जिह्वास्तंभनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु ऐं ग्लौं ऐं ठः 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 हुं फट् स्वाहा नमः। कल्लोलोल्लसितामिताब्धिलहरी मध्ये विराजन्मणिद्वीपे कल्पकवाटिका परिवृते कादम्बवाट्युज्ज्वले। रत्नस्तंभ सहस्र निर्मित सभा मध्ये विमानोत्तमे। चिंतारत्न विनिर्मिते जननिते सिंहासनं भावये। दुर्गे कात्यायनी देवी शांभवी शंकर प्रिये। मया भक्त्या कृतां पूजां गृहाणत्वं सुरेश्वरे। ऐं ग्लौं ऐं पंचम्यै नमः ध्यायामि। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। एनाङ्कानलभानुमण्डलसच्छ्रीचक्रमध्ययस्थितां बालाकद्युतिभासुरां करतलैः पाशाङ्कुशौ बिभ्रतीं प्रसन्नवदनां कौसुम्भवर्णां शुकां तां त्वां चंद्रकलावतं समकुटां चारुस्मितां भावये। ऐं ग्लौं पंचम्यै नमः हृदयकमले आवाहयामि। ओम तां आवह जातवेदो लक्ष्मी मनपगामिनी। यस्यां हिरण्यं विन्देयं पुरुषानहम्। ईशानादि महेश रुद्र शचि षड्ब्रह्माण्ड पादोन्नतां लक्ष्म्यालंकृत दिव्य रत्न विलसत्सिंहासने सुस्थिरे। ईषद्भक्तितया त्वदीय चरणाम्भोजार्चिनो वित्तवान्। इच्छा ज्ञान क्रियात्मिकासनमिदं दास्यामि ते शाम्भवी। ऐं ग्लौं पंचम्यै नमः नवरत्न खचित हेम सिंहासनं समर्पयामि। ओम अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां। लक्ष्मी ज्ञान सुधार्णवजलेनापूर्य पात्रार्घ्यकं लक्तालंकृत पाद पंकजयुगं संक्षाल्य भक्त्या पुनः। लक्ष्मीरञ्जित हेमधाम कलशेनापूर्य शीताम्बुना। आचम्यार्थमिदं प्रकल्पितमहं गृह्णातु ते शाम्भवी। ऐं ग्लौं पंचम्यै नमः पादयोः पाद्यं समर्पयामि। कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् ह्रींकारोद्य सुवर्णकल्पितकलालङ्कार सिंहासने ह्रींकारान्त सरस्वती च यमुना गंगा जलैरावृतम् ह्रींकारादि समस्त शुद्ध कलशैः संस्तूयमानं मुदा ह्रींकारान्तित हेमवर्ण महिमा ह्रींकारनाद प्रिये ऐं ग्लौं पंचम्यै नमः। हस्तयोः अर्घ्यं समर्पयामि। चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोक देवजुष्टामुदारां तां पद्मिनीं ह्रीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। धैराचमनीयकं तव जलैर्भक्त्या मया कल्पितं कारुण्यामृतवारिधे तदखिलं सन्तुष्टये कल्प्यताम्। गंगा नर्मद पुण्यतोयविमलैरानीय भक्त्या पुनः आचम्यार्थमिदं प्रकल्पितमहं गृह्णातु ते शाम्भवी। ऐं ग्लौं पंचम्यै नमः। मुखे शुद्ध आचमनं समर्पयामि। तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। गोक्षीरैर्मधुशर्करैश्च मिलितं चाज्यं नवन्निर्मलम् भक्त्या नीतमिदं मया च सुभगे सन्नारिकेलाम्बुभिः। स्नानार्थं तु ददामि ते शुभकरे भानुप्रभाभास्वरम्। वस्त्रं दास्यतु ते त्रिलोकजननी गृह्णीष्व माहेश्वरी। ऐं ग्लौं पंचम्यै नमः। मधुपर्कं समर्पयामि। यथा पंचामृतस्नानम्। ॐ आप्यायस्व समेतु विश्वतः सोमवृष्णियं भवावाजस्य संगधे क्षीरेण स्नपयामि। दधिक्रावण्णो अकारिषं जिष्णोरश्वस्य वाजिनः स्वरभिनो मुखाकरत्प्रण आयोगुंशितारिषतु दध्ना स्नपयामि। शुक्रमसि ज्योतिरसि तेजोऽसि देवो वत्सवितोत्पुनात्वच्छिद्रेण सूर्यस्य रश्मिभिः आज्येन स्नपयामि। मधुवाता अर्तायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वोषधीः। मधुनक्तमुतोषसि मधुमत्पार्थिवगुम्रजः मधुद्यौरस्तु नः पिता। मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माध्वीर्गावो भवन्तु नः। मधुना स्नपयामि। स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये। शर्करया स्नपयामि। याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगुंहसः फलोदकेन स्नपयामि। ॐ उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धं ददातु मे। लक्ष्मी योगि जनस्य रक्षित जगज्जाले विशाले क्षणे प्रालेयाम्बुपटीर कुङ्कुमल सत्कर्पूर मिश्रोदकैः गोक्षीरैरपि नारिकेल सलिलैः शुद्धोदकैर्मन्त्रितैः स्नानं देवि विधेहि मङ्गलतनुं गाङ्गेय कुम्भोद्भवैः। ऐं ग्लौं पंचम्यै नमः। शुद्धोदक स्नानं समर्पयामि। अन्ते शुद्ध आचमनं समर्पयामि। क्षुत्पिपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहं अभूतमसमृद्धिं च सर्वान् निर्णद मे गृहात्। हंसारूढतनु प्रकाश सभगे क्षौमाम्बरं भक्तितः हंसस्फाटिक चन्द्रिका भविमलं दत्त्वा शतोत्पर्यकम् हारालङ्कृत देवि रक्षण भरामानन्दमन्दस्मिताम् वेद्यातीतमधातु सन्त विभवामाराधयाम्यम्बिकाम्। ऐं ग्लौं पंचम्यै नमः। माताजी ऐं ग्लौं पंचम्यै नमः। सतांबूल हरिद्रा कुंकुम सहित कंचुक सहिता चीरं समर्पयामि नमः। ओम गंधद्वारान् दुराधर्षां नित्यपुष्टां करीषिणीं। ईश्वरीकुं सर्वभूतानां तामिहोपह्वये श्रीम् मुक्तासन्ततयज्ञसूत्रममलं माणिक्यदन्तोद्भवम् नानारत्नविचित्रितं शुभकरं भानुप्रभाभास्वरं सर्वालङ्कृतहेमरत्नचषके माणिक्यपात्रान्विते सल्लापाञ्चितरत्नविफलये गृह्णातु ते शाम्भवे। ऐं ग्लौं पंचम्यै नमः। उपवीतं समर्पयामि। हंसैरप्यतिलोभनीयगमने हारावलीमुज्ज्वलां हिन्दोळद्युति हेमपूरितकरे हेमाङ्गदे कङ्कणे मञ्जीरौ मणिकुण्डलौ मुकुटमप्यर्थेन्दुचूडामणिं नासामौक्तिकमङ्गुलीयकटके काञ्चीमपि स्वीकुरु। ऐं ग्लौं पंचम्यै नमः। नानाविध आभरणानि समर्पयामि। काममाकूतं वाचः सत्यमशीमहि पशूनागुं रूपमन्नस्य मयि श्रेश्रयतां यशः सर्वाङ्गे घनसार कुङ्कुमलसत्श्रीगन्धपङ्काङ्कितं कस्तूरीतिलकं च फालफलके गोरोचनापत्रकं गण्डादर्शनमण्डले नयनयोर्दिव्याञ्जनं तेऽर्पितं कण्ठाब्जे मृगनाभिपङ्कममलं त्वत्प्रीतये कल्प्यताम्। ऐं ग्लौं पंचम्यै नमः। नानाविध परिमल पत्र पुष्पाणि समर्पयामि नमः। ओम कर्दमेन प्रजा भूता मयि संभव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी कल्हारोत्पलमल्लिका वकुलकैः सौवर्णपङ्केरुहैः जाजी चम्पकमालते वकुलकैर्मन्दारकुन्दादिभिः केतक्याः करवीरकैः बहुविधैः पुष्पस्रजो मालिकाः संकल्पेन समर्पयामि वरदे त्वत्प्रीतये कल्प्यताम्। ऐं ग्लौं पंचम्यै नमः। नानाविध परिमल पत्र पुष्पाणि समर्पयामि नमः। हरिद्रं च मया नीतं देवी कल्याणदायिनि सौभाग्यवर्धनं दिव्यं ददामि हरवल्लभे। हरिद्राचूर्णं समर्पयामि। कुङ्कुमं शोभनं दिव्यं सर्वदा मङ्गलप्रदं मया नीतं महादेवि तुभ्यं दास्यामि सुन्दरे इति कुङ्कुम विलेपनं समर्पयामि। ऐं ग्लौं सर्वदेवता पूज्यमान पादश्रियै नमः। पादौ पूजयामि। ऐं ग्लौं गिरिचक्ररथारूढायै नमः। गुल्फौ पूजयामि। क्रियाशक्तिस्वरूपिण्यै नमः। जानुने पूजयामि। कर्म प्रेरण रूपायै नमः। कटिं पूजयामि। भक्तार्तिशमन्यै नमः। स्तनौ पूजयामि। हलमुसलादि आयुधधारिण्यै नमः। बाहून् पूजयामि। निग्रहानुग्रह दक्षायै नमः। कण्ठं पूजयामि। कोलास्यायै नमः। मुखं पूजयामि। जगद्वर्तन कारणायै नमः। नासिकां पूजयामि। भक्तानुग्रहशीलिन्यै नमः। नेत्राणि पूजयामि। इच्छाशक्तिस्वरूपिण्यै नमः। कर्णौ पूजयामि। चंद्रशेखरायै नमः। शिरः पूजयामि। शुभालंकृतये नमः। सर्वाण्यंगानि पूजयामि। ओम उच्चाटने शक्ति सेवितायै श्री वाराही देव्यै नमः। ओम उच्चाटने शक्ति सेवितायै श्री वाराही देव्यै नमः। ओम शोषणे शक्ति सेवितायै श्री वाराही देव्यै नमः। ओम शोषणे शक्ति सेवितायै श्री वाराही देव्यै नमः। ओम ऐं ग्लौं मारणे शक्ति सेवितायै वाराह्यै नमः। मारणेश शक्ति सेवितायै श्री वाराही देव्यै नमः। त्रासने भीषणे शक्ति सेवितायै श्री वाराही देव्यै नमः। भीषणेश शक्ति सेवितायै श्री वाराही देव्यै नमः। त्रासने शक्ति सेवितायै श्री वाराही देव्यै नमः। त्रासनेश शक्ति सेवितायै श्री वाराही देव्यै नमः। कंपने शक्ति सेवितायै श्री वाराही देव्यै नमः। कंपनेश शक्ति सेवितायै श्री वाराही देव्यै नमः। आज्ञा विवर्तिनी शक्ति सेवितायै श्री वाराही देव्यै नमः। आज्ञा विवर्तनीश शक्ति सेवितायै श्री वाराही देव्यै नमः। वस्तुजातेश्वरी शक्तिसेवितायै श्री वाराही देव्यै नमः। सर्वसम्पादनीश्वरी शक्तिसेवितायै श्री वाराही देव्यै नमः। अथ अष्टोत्तरशतनामार्चनम् ओम ऐं ग्लौं। वराहवदनायै नमः। वाराह्यै नमः। वररूपिण्यै नमः। क्रोडाननायै नमः। कोलमुखयै नमः। जगदम्बायै नमः। तारुण्यै नमः। विश्वेश्वर्यै नमः। शङ्खिन्यै नमः। चक्रिण्यै नमः। खड्गशूलगदाहस्तायै नमः। मुसलधारिण्यै नमः। हलसकादिसमायुक्तायै नमः। भक्तानाम् अभयप्रदायै नमः। इष्टार्थदायिन्यै नमः। घोरायै नमः। महाघोरायै नमः। महामायायै नमः। वार्ताल्यै नमः। जगदीश्वर्यै नमः। अंधे अंधिन्यै नमः। रुन्धे रुन्धिन्यै नमः। जंभे जंभिन्यै नमः। मोहे मोहिन्यै नमः। स्तंभे स्तंभिन्यै नमः। देवेश्यै नमः। शत्रुनाशिन्यै नमः। अष्टभुजायै नमः। चतुर्हस्तायै नमः। उन्मत्तभैरवाङ्कस्थायै नमः। कपिललोचनायै नमः। पंचम्यै नमः। लोकेश्यै नमः। नीलमणिप्रभायै नमः। अंजनाद्रिप्रतीकाशायै नमः। सिंहारूढायै नमः। त्रिलोचनायै नमः। श्यामलायै नमः। परमायै नमः। ईशान्यै नमः। नीलायै नमः। इंदीवरसन्निभायै नमः। घनस्तनसमोपेतायै नमः। कपिलायै नमः। कलात्मिकायै नमः। जगद्धारिण्यै नमः। भक्तोपद्रवनाशिन्यै नमः। सगुणायै नमः। निष्कलायै नमः। विद्यायै नमः। नित्यायै नमः। विश्ववशंकर्यै नमः। महारूपायै नमः। महेश्वर्यै नमः। महेन्द्रितायै नमः। विश्वव्यापिन्यै नमः। देव्यै नमः। पशूनाम् अभयंकर्यै नमः। कालिकायै नमः। भयदायै नमः। बलिमांस महाप्रियायै नमः। जयभैरव्यै नमः। कृष्णांगायै नमः। परमेश्वरवल्लभायै नमः। सुधायै नमः। स्तुत्यै नमः। सुरेशान्यै नमः। ब्रह्मादिवरदायिन्यै नमः। स्वरूपिण्यै नमः। सुराणाम् अभयप्रदायै नमः। वराहदेह संभूतायै नमः। श्रोणीवारालसे नमः। क्रोधिन्यै नमः। नीलास्यायै नमः। शुभदायै नमः। अशुभवारिण्यै नमः। शत्रूणां वाक्स्तंभनकारिण्यै नमः। शत्रूणां गतिस्तंभनकारिण्यै नमः। शत्रूणां मतिस्तंभनकारिण्यै नमः। शत्रूणाम् अक्षिस्तंभनकारिण्यै नमः। शत्रूणां मुखस्तंभिनिकारिण्यै नमः। शत्रूणां जिह्वास्तंभनकारिण्यै नमः। शिष्टानुग्रहरक्षिण्यै नमः। सर्वशत्रुक्षयंकर्यै नमः। सर्वशत्रु साधनकारिण्यै नमः। सर्वशत्रु विद्वेषणकारिण्यै नमः। सर्वशत्रु भैरवी प्रियायै नमः। मंत्रात्मिकायै नमः। यंत्ररूपायै नमः। तंत्ररूपिण्यै नमः। पीठात्मिकायै नमः। देवदेव्यै नमः। श्रेयस्कर्यै नमः। चिंतितार्थप्रदायिन्यै नमः। भक्तालक्ष्मी विनाशिन्यै नमः। सर्वसंपत्प्रदायै नमः। सौख्यकारिण्यै नमः। बाहुवाराह्यै नमः। स्वप्नवाराह्यै नमः। भगवत्यै नमः। ईश्वर्यै नमः। सर्वाराध्यायै नमः। सर्वमयायै नमः। सर्वलोकात्मिकायै नमः। महिषासनायै नमः। बृहद्वाराह्यै नमः। వైఫై అది ఆన్ చేసుకోమను, ఇంటర్నెట్ ఆన్ చేసుకోమను. ముందు ఆడవాళ్ళంతా ఒక్కొక్కరుగా రండి, అక్కడ పక్కన కూర్చోండి. ఒక 10 శ్లోకాలు అయిన తర్వాత ఇంకొకళ్ళు అలా వస్తే సరిపోతుంది. ఓం అన్నీ తగ్గించేసేటేంటి? ధ్యాన శ్లోకం ఏంటి? మొదట లలిత ధ్యాన శ్లోకం అన్నీ తీసేసి సగం సగం తీసి మా అందరూ లలిత మొదలు పెట్టచ్చు. ఓం సింధూరారుణ విగ్రహాం త్రినయనాం మాణిక్యమౌళి స్ఫురత్తారానాయక శేఖరాం స్మితముఖీమాపీనవక్షోరుహాం పాణిభ్యామణిపూర్ణరత్నచషకం రక్తోత్పలం బిభ్రతీం సౌమ్యాం రత్నఘటస్థ రక్తచరణాం ధ్యాయేత్ పరామంబికాం. అసలు పడిపోతారు లోపలికి. మీరు ఉండండి చివరి దాకా, ఒక్కొక్కళ్ళు పక్కకు వచ్చి చేస్తారు. కరుణాతరంగితాక్షీం ధృతపాశాంకుశపుష్పబాణచాపాం అనిమాదిభిరావృతాం మయూఖైః అహమిత్యేవ విభావయే భవానీం ధ్యాయేత్ పద్మాసనస్థాం వికసితవదనాం పద్మపత్రాయతాక్షీం హేమాభాం పీతవస్త్రాం కరకలితలసద్ధేమ పద్మాం వరాంగీం సర్వాలంకారయుక్తాం సతతమభయదాం భక్తనమ్రాం భవానీం శ్రీవిద్యాం శాంతమూర్తిం సకలసురనుతాం సర్వసంపత్ప్రదాత్రీం సకుంకుమ విలేపనామణికచుంబికస్తూరికాం సమందహసితే క్షణాం సశరచాప పాశాంకుశాం అశేషజనమోహినీమరుణమాల్యభూషాంబరాం జపాకుసుమ భాసురాం జప విధౌ స్మరేదంబికాం. ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః. ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః. ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః. శ్రీమాతా శ్రీ మహారాజ్ఞి శ్రీమత్సింహాసనేశ్వరి చిదగ్నికుండ సంభూత దేవకార్య సముద్యత ఉద్యద్భాను సహస్రాభా చతుర్బాహు సమన్విత రాగస్వరూప పాషాఢ్యా క్రోధాకారాంకుశోజ్వల మనోరూపేక్షుకోదండ పంచతన్మాత్ర సాయక నిజారుణ ప్రభాపూర మజ్జద్ బ్రహ్మాండ మండల చంపకాశోక పున్నాగ సౌగంధిక లసత్కచ కురువింద మణిశ్రేణి కనత్కోటీరమండిత అష్టమీ చంద్ర విభ్రాజాదళిక స్థల శోభిత ముఖచంద్ర కలంకాభా మృగనాభి విశేషక వదన స్మర మాంగళ్య గృహతోరణ చిల్లిక వక్త్రలక్ష్మీ పరివాహ చలన్మీ నాభలోచన నవచంపక పుష్పాభా నాసాదండ విరాజిత తారాకాంతి తిరస్కారీ నాసాభరణ భాసుర కదంబ మంజరీ క్లుప్త కర్ణపూర మనోహర యుగళీభూత తపనోడుపమండల పద్మరాగశిలాదర్శ పరిభావి కపోలభూ నవ విద్రుమ బింబ శ్రీణ్యకారి రస శుద్ధ విద్యాంకురాకార ద్విజ పంక్తి ద్వయోజ్వల కర్పూర వీటికామోద సమాకర్ష దిగంతర నిజ సల్లాప మాధుర్య వినిర్భత్సిత కచ్చపి మందస్మిత ప్రభాపూర మజ్జత్కామేశ మానస అనాకలిత సాదృశ్య చుబుక శ్రీ విరాజిత కామేశ బద్ధ మాంగళ్య సూత్ర శోభిత కంధర కనకాంగద కేయూర కమనీయ భుజాన్విత రత్నగ్రైవేయ చింతాకలోల ముక్తా ఫలాన్విత। ईश्वर प्रेम रत्नमणि प्रतिपणस्तनि नाभ्यालवाल रोमाली लता फल कुचद्वयी लक्ष्य रोमलता धारता समुन्नेय मध्यम स्तन भारदळन् मध्य पट्टबन्ध वलित्रया अरुणारुण कौसुंभ वस्त्र भास्वत्कटे तटे रत्न किंकिणिकारम्य रशनादाम भूषित कामेश ज्ञात सौभाग्य मार्दवो रुद्वयान्विता माणिक्य मकुटाकार जानुद्वय विराजिता इंद्रगोप परिक्षिप्त स्मरतो नाभजंघिका गूढ़गुल्फा कूर्म पृष्ठ जयिष्णु प्रपदान्विता नखदीधित संचन्न नमज्जन तमो गुण पदद्वय प्रभाजाल पराकृत सरोरुह शिंजानमणि मंजीर मंडित श्रीपदाम्बुजा मराली मंदगमला महालावण्यशेवधि सर्वारुणानवद्यांगी सर्वाभरण भूषिता शिवकामेश्वरांकस्था शिवा स्वाधीन वल्लभा सुमेरु शृंग मध्यस्था श्रीमन्नगर नायिका चिंतामणिगृहांतस्था पंचब्रह्मासनस्थिता तवे संस्था कदम्ब वनवासिनी सुधा सागर मध्यस्था कामाक्षी कामदायिनी देवर्षिगण संघातस्तूयमानात्मवैभव भण्डासुरवधोद्युक्त शक्तिसेना समन्विता संपत्करी समारूढ़ सिंधुरव्रज सेविता अश्वारूढ़ाधिष्ठिताश्वकोटिकोटिभिरावृता चक्रराजरथारूढ़ सर्वायुध परिष्कृता गेय चक्ररथारूढ़ मंत्रिणी परिसेविता किरिचक्ररथारूढ़ दंडनाथा पुरस्कृता ज्वालामालिनिका क्षिप्तवह्नि प्राकार मध्यगा वधोद्युक्त शक्ति विक्रम हर्षिता नित्या पराक्रमाटोपनिरीक्षण समुत्सुका भण्डपुत्रवधोद्युक्त बाला विक्रमनंदिता मंत्रिण्यम्बा विरचित विषंग वधतोषिता विशुक्र प्राणहरण वाराही वीर्यनंदिता कामेश्वर मुखालोक कल्पित श्री गणेश्वर महागणेश निर्भिन्न विघ्न यंत्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्र वर्षिणी करांगुलि नखोत्पन्न नारायण दशाकृति निर्दग्धा सुरसैनिका स्वरास्त्र निर्दग्धा सभंडा सुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादि देव संस्तुत वैभव हर नेत्राग्नि संदग्ध काम संजीवनौषधि श्रीमद्वाग्भवकूटैक स्वरूप मुख पंकजा कंठाधः कटिपर्यंत मध्यकूट स्वरूपिणी शक्तिकूटैकतापन्न कट्यधो भागधारिणी मूल मंत्रात्मिका मूलकूटत्रय कलेबरा कुलामृतैक रसिका कुल संकेत पालिनी कुलांगना कुलांतस्था कौलिनी कुलयोगिनी अकुला समयांतस्था समयाचार तत्परा मूलाधारैक निलया ब्रह्मग्रंथि विभेदिनी मणिपूरांतरुदिता विष्णुग्रंथि विभेदिनी आज्ञा चक्रांतरालस्था रुद्रग्रंथि विभेदिनी सहस्राराम्बुजारूढ़ा सुधासाराभिवर्षिणी तटिलता समरुति षट्चक्रोपरि संस्थिता महाशक्तिः कुंडलिनी बिसतन्तु तनीयसी भवानी भावना गम्या भवारण्य कुठारिका भद्रप्रिया भद्रमूर्तिर्भक्त सौभाग्यदायिनी भक्तिगम्या भक्तिवश्या भयापह शांभवी शारदाराध्या शर्वाणी शर्मदायिनी शांकरी श्रीकरी साध्वी शरच्चंद्र निभानना शातोदरी शांतिमती निराधारा निरंजना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शांता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपंचा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवध्या निरंतरा निष्कारणा निष्कलंका निरुपाधिर्निरीश्वरा निरागारागमथनी निर्मदा मदनाशिनी निश्चिंता निरहंकारा निर्मोहा मोहनाशिनी निर्ममा ममता हंत्री निष्पापा पापनाशिनी निष्क्रोधा क्रोध शमनी निर्लोभा लोभनाशिनी निस्संशया संशयघ्ने निर्भवा भवनाशिनी निर्विकल्पा निराबाधा। भेदनाशिनी निर्नाशा मृत्युमथने निष्क्रिया निष्परिग्रह निस्तुला नीलचिकुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा दुष्टदूरा दुराचार शमने दोषवर्जिता सर्वज्ञा सान्द्र करुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमंगला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमंत्र स्वरूपिणी सर्वयंत्रात्मिका सर्वतंत्र रूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया महापूज्या महापातकनाशिनी महासत्वा महाशक्तिर्महारतिः महाभोगा महेश्वर्या बला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी महातंत्रा महामंत्रा महायंत्रा महासना महायागक्रमाराध्या महाभैरव पूजिता महेश्वर महाकल्प महातांडव साक्षिणी महाकामेश महिषी महात्रिपुर सुंदरी चतुष्षष्ट्युपचाराध्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटि योगिनी गणसेविता मनुविद्या चंद्र विद्या चंद्रमंडल मध्यगा चारुरूपा चारुहासा चारु चंद्र कलाधरा चराचर जगन्नाथ चक्रराज निकेतना पार्वती पद्मनयना पद्मराग समप्रभा पंचप्रेतासनासीना पंचब्रह्म स्वरूपिणी चिन्मयी परमानंदा विज्ञान घन रूपिणी ध्यान ध्यातृध्येय रूपा विवर्जिता विश्वरूपा जागरणे स्वपन्ती तैजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्रे ब्रह्मरूपा गोत्रे गोविंद रूपिणी संहारिणी रुद्ररूपा तिरोधानकरीश्वरी सदाशिवानुग्रहदा पंचकृत्य परायणा भानुमंडल मध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभ सहोदरी उन्मेष निमिषोत्पन्न विपन्न भुवनावलिः सहस्राक्षे सहस्रपात आब्रह्मकीट जननी वर्णाश्रम विधायिनी निजाज्ञा रूप निगमा पुण्या पुण्य फलप्रदा श्रुति सीमंत सिंदूरी कृतपादाब्ज धूलिका सकलागम संदोह शुक्ति संपुट मौक्तिका पुरुषार्थ प्रदा पूर्णा भोगिनी भुवनेश्वरी अंबिकानादि निधना नारायणी नादरूपा नामरूप विवर्जिता ह्रींकारी ह्रीमती हृदया हेयोपादेय वर्जिता राजराजार्चिता राज्ञी रम्या राजीवलोचना रंजनी रमणी रस्यारणत्किंकिणी मेखला रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसघ्नी रामा रमण लंपटा कलारूपा कदम्ब कुसुम प्रिया कल्याणी जगति कंदा करुणा रससागर कलावती कलालापा कांता कादंबरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेद वेद्या विंध्याचल निवासिनी विधात्री वेद जननी विष्णुमाया विलासिनी क्षेत्र स्वरूपा क्षेत्रेशी क्षेत्र क्षेत्रज्ञपालिनी क्षय वृद्धि विनिर्मुक्ता समर्चिता विजया विमला वन्द्या वन्दारु जनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाश विमोचनी संहृता शेषपाषण्डा सदाचार प्रवर्तिका तापत्रयाग्नि संतप्त समाह्लादन चंद्रिका तरुणी तापसाराध्या तनुमध्या तमोपहा क्ष्यार्था चिदेक रसरूपिणी स्वात्मानंदल विभूता ब्रह्माद्यानंद संतति परा प्रत्यक्षिते रूपा पश्यन्ते परदेवता मध्यमा वैखरी रूपा भक्तमानस हंसिका कामेश्वर प्राणनाडी कृतज्ञा काम पूजिता जया जालंधर स्थिता ओड्यान पीठ निलया बिंदुमंडलवासिनी रहो यागक्रमाराध्या रहस्तर्पण तर्पिता सद्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता। षडङ्गदेवतायुक्ता षाड्गुण्य परिपूरिता नित्यक्लिन्ना निरुपमा निर्वाण सुखदायिनी नित्या षोडशिकारूपा श्रीकण्ठार्थ शरीरिणी प्रभावते प्रभारूपा प्रसिद्धा परमेश्वरी मूल प्रकृतिरव्यक्ता व्यक्ता व्यक्त स्वरूपिणी व्यापिनी विविधाकारा विद्या विद्या स्वरूपिणी कुमुदाह्लाद कौमुदी भक्तहार्दतमो भेदा भानुमद्भानु संतति शिवदूते शिवाराध्या शिवमूर्ति शिवंकरी शिवप्रिया शिवपरा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचा मगोचरा चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृतिः संध्या द्विजवृंद निषेविता तत्त्वासना तत्त्वमयी पंचकोशांतरस्थिता निस्सीम महिमा नित्य यौवना मदशालिनी मदघूर्णित रक्ताक्षी मदपाटल गंधभूः चंदनद्रव दिग्धांगी चांपेय कुसुम प्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी नित्य तत्पर सेविता कुमारगणनाथांबा तुष्टिः पुष्टिर्मतिर्धृतिः शांति स्वस्तिमते कांतिर्नंदिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलया चलवासिनी सुमुखी नलिनी शुभ्रो शोभना सुरनायिका कालकंठी कांतिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्ध विद्या विशुद्ध चक्र निलया रक्तवर्णा त्रिलोचना खट्वांगादि प्रहरणा वदनैक समन्विता पायसान्न प्रियात्मकस्था पशुलोक भयंकरी अमृतादि महाशक्ति संवृता डाकिनीश्वरी अनाहताब्जलया श्यामा भावदनद्वया दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिर संस्थिता कालरात्र्यादिशक्त्यौघव्रता स्निग्धौदन प्रिया महावीरेन्द्र वरदा राकिन्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रय संयुता वज्राधिकायुधोपेता डामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा समस्त भक्त सुखदा लाकिन्यम्बा स्वरूपिणी स्वाधिष्ठानाम्बुजगता चतुर्वक्त्र मनोहरा शूलाद्यायुध संपन्ना पीतवर्णातिगर्विता मेदो निष्ठा मधुप्रीता बंदिन्यादि समन्विता दद्धयन्नासक्त हृदया डाकिनी रूपधारिणी मूलाधाराम्बुजारूढ़ा अंकुशादि प्रहरणा वरदादि निषेविता मुद्गौदनासक्त चित्ता साकिन्यम्बा स्वरूपिणी आज्ञा चक्राब्जलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्य शक्ति समन्विता हरिद्रार्णैक रसिका हाकिनी रूपधारिणी सहस्रदल पद्मस्था सर्वायुधधरा शुक्ल संस्थिता सर्वतो मुखे सर्वौदन प्रीत चित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा पुण्यकीर्त्यः पुण्यलभ्या पुण्यश्रवण कीर्तना पुलोमजार्चिता बन्धमोचने बन्धुरालका विमर्शरूपिणी जगत्प्रसोः सर्वव्याधि प्रशमने सर्वमृत्यु निवारिणी अग्रगण्या चिन्त्य रूपा कलिकल्मषनाशिनी कात्यायनी कालहंत्री कमलाक्ष निषेविता तांबूल पूरित मुखे मुड़ा दाडिमे कुसुम प्रभा मृगाक्षी मोहिनी मुख्या मृणानी मित्ररूपिणी नित्यतृप्ता भक्त निधिर्नियंत्री निखिलेश्वरी मैत्र्यादिवासना लभ्या महाप्रलय साक्षिणी पराशक्तिः परानिष्ठा प्रज्ञान घनरूपिणी माध्वी पानालसामत्ता मातृका वर्णरूपिणी महाकैलास निलया मृणाल मृदुदोर्लता महनीया दया मूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्री षोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्ष किंकरी भूता कमला कोटि सेविता शिरस्थिता चंद्रनिभा फालस्थेन्द्र धनुः प्रभा हृदयस्थार विप्रख्यात गुणांतर दीपिका दाक्षायणी दैत्यहंत्री दक्ष यज्ञ विनाशिनी धरांदोलित दीर्घाक्षी कलिन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता गोजन्मभूः देवेशी दण्डनीतिस्था दहराकाशरूपिणी। तिथिमंडल पूजिता काव्यालाप विनोदिनी सचामर रमावाणी सव्यदक्षिण सेविता आदिशक्ति रमेयात्मा परमा पावना कृति अनेक कोटि ब्रह्मांड जननी दिव्य विग्रह क्लींकारी केवला गुह्या कैवल्य पददायिनी त्रिमूर्तिस्त्रिदशेश्वरी त्र्यक्षरी दिव्य गंधाढ्या सिंदूर तिलकेश्वरी राज्यदायिनी राज्यवल्लभ राजत्कृपा राजपीठ निवेशित निजाश्रिता राज्यलक्ष्मी कोशनाथा चतुरंग बलेश्वरी साम्राज्यदायिनी सत्यसंधा सागर मेखला दीक्षिता दैत्य शमनी सर्वलोक वशंकरी सर्वार्थदात्री सावित्री देशकाला परिच्छिन्ना सरस्वती शास्त्रमयी गुहांबा गुह्यरूपिणी सर्वोपाधि विनिर्मुक्ता संप्रदायेश्वरी साध्वी गुरुमंडल रूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती महा कोमलांगी गुरुप्रिया स्वतंत्रा सर्वतंत्रेशे दक्षिणामूर्तिरूपिणी सरकादि समाराध्या शिवज्ञान प्रदायिनी चित्कलानंद कलिका प्रेम रूपा प्रियंकरी नाम पारायण प्रीतानंद विद्या नटेश्वरी मिथ्या जगदधिष्ठान लास्य प्रियालयकरे लज्जारंभादिवंदिता भवदावसुधा वृष्टिः पापारण्यदवानला दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा भाग्याब्धिचंद्रिका भट्टचित्तकेकि घना घना रोगपर्वतदम्भो निर्मृत्युदारु कुठारिका महेश्वरी महाकाली महाग्रासा महासना अपर्णा चंडिका चंडमुंडासुरनिषोदिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदात्री सुभगा त्र्यंबगा त्रिगुणात्मिका सर्गापवर्गदा शुद्धा ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुराधर्षा पाटली कुसुम प्रिया महती मेरुनिलया मंदार कुसुम प्रिया वीराराध्या विराट रूपा प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्तांड भैरवाराध्या मंत्रिणी न्यस्तराज्यधो त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा सत्यज्ञानानंदरूपा सामरस्य परायणा कवर्दिनी कलामाला कामधुक् कामरूपिणी कलानिधिः काव्यकला रसज्ञा रससेवधिः पुष्पा पुरातना पूज्या पुष्करा पुष्करेक्षणा परं ज्योतिः परं धाम परमाणुः परात्परा परमंत्र विभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानस हंसिका सत्यव्रता सत्यरूपा सर्वांतर्यामिनी सती ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचंडाज्ञा प्रतिष्ठा प्रकटाकृति प्राणेश्वरी प्राणदात्री पंचाशत्पीठरूपिणी विशृंखला विविक्तस्था उयत्प्रसूः मुकुंदा मुक्तिनिलया मूल विग्रहरूपिणी भावज्ञा भवरोगघ्नी छंदस्सारा शास्त्रसारा मंत्रसारा तलोदनी उदार कीर्ति उद्दाम वैभवा वर्णरूपिणी जन्म मृत्यु जरा तत्त जन विश्रांति दायिनी सर्वोपनिषदुद्घुष्टा शांत्यतीत कलात्मिका गंभीरा गगनांतस्था कल्पनारहिता काष्ठा कांता कांतार्थ विग्रह कार्य कारण निर्मुक्ता कामकेलि तरंगिता कनक कनक ताटंका लीला विग्रह धारिणी अजाक्षय निर्मुक्ता मुग्धा क्षिप्र प्रसादिनी अंतर्मुख समाराध्या त्रयी त्रिवर्ग निलया त्रिस्था त्रिपुरमालिनी निरामया निरालंबा स्वात्मा रामा सुधाश्रुति संसार पंक निर्मग्न समुद्धरण पंडित वल्य पददायिनी स्तोत्र प्रिया स्तुतिमते श्रुति संस्तुत वैभवा मनस्विनी मानवते महेशी मंगलाकृते विश्वमाता जगद्धात्री विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पंचयज्ञ प्रिया पंचप्रेतमंचाधिशायिनी पंचमी पंचभूतेशी पंचसंख्योपचारिणी शाश्वती शाश्वत ऐश्वर्या शर्मदा धराधर सुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बंधूक कुसुम प्रख्या बाला लीला विनोदिनी सुमंगली सुखकरी सुवासिन्यच्चन प्रीता शोभना शुद्ध मानसा बिंदु सर्पण संतुष्टा पूर्वजा त्रिपुरांबिका दश मुद्रा समाराध्या त्रिपुरा श्री वशंकरी ज्ञान मुद्रा ज्ञान गम्या ज्ञान ज्ञेय स्वरूपिणी योनि मुद्रा त्रिखंडेशी त्रिगुणांबा त्रिकोणगा वांछितार्थ प्रदायिनी अभ्यासातिशय ज्ञाता षडध्रातीतरूपिणी अव्याज करुणा मूर्तिरज्ञानध्रांत दीपिका आबाल गोप विदिता सर्वानुल्लंघ्य शासना श्री चक्रराजलया श्रीमत्त्रिपुर सुंदरी श्री शिवा शिव शक्तिये रूपिणी ललितांबिका। सर्वं జగదంబార్పణమస్తు. ఒక 10 నిమిషాలు అందరూ బయటకు వెళ్ళి मन्त्राराधनपूर्वकं सुनिहितं नीराजनं गृह्यताम्। अग्निर्नः पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विचक्षणम् अविरासञ्जुहोतन यस्य भान्तिरश्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वाः स कृत्तिकाभिरभिसंवसानः अग्निर्नो देवस्य विदेहधातु। संतपश्रीरस्तु समस्त सन्मंगलानि भवन्तु नित्यश्रीरस्तु नित्यमंगलानि भवन्तु। समस्त मंडप देवताभ्यो नमः। आनंदकर्पूरमंगल आरार्तिकं समर्पयामि नमः। అలాగే ఓం జాతవేదసే సునవాభసోమరాతీయతో విదహాతి వేదః పురుషదతి దుర్గాణి విశ్వానామేవ సింధురితాప్యగ్నిః తామగ్నివర్ణాం తపసా జగతే దుష్టానాం దుర్గాదేవీం శర్వమహం ప్రపద్యే సుతరసే నమః। पुष्पवृद्धे बहुलानभुर्वे भवादोनो यतनयो यशयोः विश्वानिनो दुर्गः जातवेदः सिन्धुर्ननावादुरितानि परिषि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविदातमोणां कृतनादितगुं सहमानमुग्रमग्निगुं हुवेम परमात् सधस्थानु दुर्गान् विश्वाक्षामद्देवो स्वाञ्चाग्ने च सौभगमायति स्व गोभिर्दुष्टमैदोषिक्तं तवेन्द्र विष्णोरुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्ता आद्यालयाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गा प्रचोदयात्। सरसजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीः श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्कुशौ पाशमभीतमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके नारायणे नमोऽस्तुते। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रीवाराह्यै नमः। तव पादमूलयोः दिव्यसुवर्ण मन्त्रपुष्पाञ्जलिं समर्पयामि। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां सदाशिवो समर्पयामि नमः। पुरसे नमः, शिरसे नमः, पृष्ठे नमः, मनसे नमः, वचसे नमः, पद्भ्यां नमः, कराभ्यां नमः, कर्णाभ्यां नमः। अष्टांग नमस्कारं समर्पयामि नमः। जय जय हे जगदम्बे भक्तवत्सले परात्परे परमपावने लोकजननी विश्वपूजिते कल्याणहेतवे नमः पार्वती पतये हर हर महादेव शंभो शंकर। ओम सोमो वा एतस्य राज्यमादत्ते यो राजा सन् राज्यो वा सोमेन यजते देवसुवामेतानि हवीगुंषि भवन्ति एतावन्तो वै देवानागुं सवाः त एवास्मै सवान् प्रयच्छन्ति तैनं पुनः सुवन्ते राज्याय देवसू राजा भवति। चतुर्वेद प्रिये चतुर्वेद सेवाम् अवधारय। ओम अग्निमीले पुरोहितं यज्ञस्य देवमृत्विजं होतारं वृद्धधातारं। स्वस्ति यजुर्वेद प्रिये यजुर्वेद सेवाम् अवधारय। ओम विषयत्वोर्जेत्वा वायवस्थ देवोऽवस्तविता प्रार्पयितु श्रेष्ठतमाय। आप्यायध्वमग्नया देवभागमूर्जस्वते पयस्वते प्रजापतेर्नमेवायुक्ष्वावामस्तेन ईशतमाघशकुं सौरुद्रस्य हेति परिमो बृहत्भ्रुवास्य गोपतौ स्यात् वीरजनस्य पशून् पाहि स्वस्ति। सामवेदप्रिये सामवेदसेवा अवधारय। ओम अग्नाय सत्सि बर्हिषि। अथर्ववेद सेवाम् अवधारय। शन्नो देवीर्विष्णय आपो भवन्तु पीतये शंयोर्विस्रावन्तु नः। అమ్మవారి మంచి పాట పాడండి ఎవరైనా. స్వస్తి ప్రజాభ్యః పరిపాలయంతాం న్యాయేన మార్గేణ మహీషాః। ఓం బ్రాహ్మణేభ్యః శుభమస్తు నిత్యం లోకాः సమస్తాः సుఖినో భవంతు। కాలే వర్షతు పర్జన్యః పృథివీ సస్యశాలిని దేశోయం క్షోభరహితः బ్రాహ్మణాः సంతు నిర్భయాः అపుత్రాः పుత్రిణः సంతు పుత్రిణः సంతు పౌత్రిణः అధనాः సధనాः సంతు జీవంతు శరదాం శతం। సర్వం జగదంబార్పణమస్తు। క్రియమాణా శ్రీ వారాహి నవరాత్ర మహోత్సవాంగత్వేన అస్మిన్ పంచమ దివసే పంచమే ప్రీత్యర్థమాచరిత విశేష శ్రీ సూక్త పూజా విధాన వీక్షకులకు పునఃస్వాగతం. మనం ఇవాళ కదంబ వనవాసిని క్షిప్ర ప్రసాదిని పౌత్రిణి అయిన వారాహి అమ్మవారికి, కదంబ వనవాసిని అయిన శ్యామల అమ్మకి, శ్రీచక్ర సింహాసిని అయిన లలిత పరభట్టారికా దేవికి ముగ్గురికి చక్కగా పూజ చేసుకున్నాం. అయితే లలితా సహస్రనామం చదువుతూ అమ్మవారికి కమలాలు సమర్పించుకున్నాం. ఇవాళ అమ్మవారి రూపము శ్వేత వారాహిగా కొలుచుకున్నాం మనము. అలాగే రేపటి రోజున ధూమ్ర వారాహిగా కొలుచుకుంటాం. శ్వేత వారాహి, శ్వేతము అనగానే ఎంతో చక్కని తెలుపు మన ముందు కనపడుతూ ఉంటుందన్నమాట. అంటే మన మనస్సు కూడా అంత తెల్లగా, ఎటువంటి నిర్మాల్యము కల్మషం లేనిదిగా అమ్మవారికి సమర్పించాలి అనేది అందరికీ తెలిసిన విషయమే. ఆ దిశగానే మన సాధన కూడా చేద్దాం. రేపటి రోజున ధూమ్ర వారాహికి అమ్మవారికి దండం పెట్టుకుందాం. రేపు ఇవాళ శ్రీచక్రార్చన జరిగింది. విశేషంగా లలితా సహస్రనామం చదువుతూ అమ్మవారికి కమలాలని సమర్పించుకున్నాం. అలాగే అక్కడ మనము హోమం కూడా చేసుకున్నాం, మూల మంత్రంతోనూ అలాగే సహస్రనామంతోనూ చేసుకున్నాం. అమ్మవారికి విశేషంగా ఇవాళ పంచమి రోజున ప్రత్యేకంగా చీరని సమర్పించమని ఒక భక్తురాలు మనకి డబ్బులు వేయడం జరిగింది. వాళ్ళు కోరుకున్నారు పింక్ కలర్ శారీ కావాలి మాకు, అదే సమర్పించండి అమ్మవారికి అని చెప్పి. చక్కగా గులాబీ రంగు అని అనొచ్చు, దానికి గ్రీన్ బార్డర్ ఉన్న శారీ తీసుకోవడం జరిగింది. అమ్మవారికి సమర్పించడం కూడా జరిగింది భక్తితో. రేపటి రోజున అమ్మవారికి ధూమ్రవారాహి అమ్మవారికి మనం దండం పెట్టుకుందాం, అలాగే పూజ కూడా చేసుకుందాం. మరి రేపటి వరకు ఉంటాను. మీ స్రవంతి.